गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वयं बोधनोर्मलः अभ्यासकार्यक्रमे कुत्र स्मः? पूर्वं प्रातः अत एव गोमत्प्रियः इत्यादो नुमादयो न लोकः प्राग् अन्तरङ्गप्रवृत्तौ तु लोकः प्राग् अन्तरङ्गप्रवृत्तौ तु स्युरेव नन्वेमपि न असमर्थसमः नन्वेमपि इति प्रतिपठनीयं। प्रातः एकः विषयः अस्ति स्त्रीप्रत्ययचानुपसर्जनेन इति या आशंका कृता तत्र मया उक्तम् आशंकायां वस्तुतः आशंका न समीचीना, परन्तु आशंका कृता, आशंका न समीचीना तथैव समाधानं भो एवम् अभिप्रायो न इति समाधानं वक्तव्यं, परन्तु तथा अनुक्त्वा पुरवर्ती यया बुद्ध्या आलोचयति तयैव बुद्ध्या अयं समाधानं वदति इति सिद्धान्ति समाधानं वदति। इदं किमर्थम्? वास्तविकं खलु एवं नास्ति इत्युच्यते चेत् समाधानं भवितुमर्हति इत्युक्तौ तत्रापि समाधानम् उक्तं। वादः अयं, वादे एवमेव कर्तव्यम्। ग्रन्थकर्तु इदमेव तात्पर्यम् इति कथं निश्चीयते इत्युक्तौ तदीयग्रन्थान्तरदर्शनेनापि अवगम्यते इति। परन्तु वस्तुतः मुख्यः अंशः कः इत्युक्तौ सः यम् अंशं चिन्तयति परिभाषार्थः बुद्धेः वादग्रन्थ कौमुद्यनन्तरं व्याख्यानग्रन्थेन बुद्धेर्विकसनं वाञ्छति। तत्र एवं रीत्या अनेके न्यायाः सन्ति। तेषु न्यायेषु उक्तरीत्यैव किमर्थं समाधानं वक्तव्यम् इति छात्राणां वैलक्षण्यं नाम बुद्धिवैलक्षण्यं यथा स्यात् इत्येतदर्थम् एवम् एकम् उपायं दर्शितवान्। तत्र कीदृशम् उपायं दर्शितवान् इत्युक्तौ इदमुक्तं तत्र एकः अंशः योजनीयः इति मया चिन्तितं। किं कः प्रश्नः आसीत्? स्त्रीप्रत्यय राजकुमारी इति एकः शब्दः स्वीकृतः। राजकुमारी इति शब्दे अस्माकं विध्यर्थं तत्र समास राजकुमारी इति शब्दः प्रत्यान्त एव इति कृत्वा पूर्वसूत्रेण अप्राप्ते अनेन सूत्रेण विधानार्थं समासग्रहणं विध्यर्थम् इत्युक्ते तत्र अन्तरङ्गपरिभाषा तेन आनीता। इदानीम् अन्तरङ्गपरिभाषायाम् आनीतायां किं जातम् इत्युक्तौ राजन्नस्कुमारीसु इति यः समासः वर्तते तत्र सुपि श्रूयमाणे एव प्रथमं समासः कृतः। कदा नियमः न प्रवर्तते इति पूर्वपक्षी चिन्तयति? स्त्रीप्रत्ययः अस्ति चेत् स्त्रीप्रत्यये प्रत्ययीकरणपरिभाषा न प्रवर्तते इति सः चिन्तयति खलु। यदा स्त्रीप्रत्ययः तदा कः नियमः न प्रवर्तते, प्रत्ययीकरणपरिभाषा नियमः न प्रवर्तते। किं समाधानं वदति अन्तरङ्गपरिभाषा सहकारं स्वीकृत्य? स्त्रीप्रत्ययोत्पत्तेः प्रागेव राजन्नस्कुमारीसु राजन्नस्कुमारीसु इत्यस्याम् अवस्थायां कदा भवतां नियमो नास्ति? स्त्रीप्रत्ययः यस्माद् विहितस्तदादितदन्तशब्दस्वरूपे खलु। कुमारी इत्यत्र यद्यपि स्त्रीप्रत्ययः श्रूयते, सः स्त्रीप्रत्ययः कस्मात् उत्पन्नः? कुमारी शब्दादेव उत्पन्नः, न तु राजकुमारशब्दात्। वयसि प्रथमे इत्यनेन कुमारी शब्दे निष्पन्ने, ततः परं राजन् शब्देन समासे राज्ञः कुमारी राजकुमारी इति। प्रत्ययीकरणपरिभाषा कदा न प्रवर्तते? यदा स्त्रीप्रत्ययः यस्माद् विहितस्तदादितदन्तविषये। इदानीं स्त्रीप्रत्ययस्तु तस्मान्न विहितः, विशिष्टान्न विहितः इति कृत्वा अत्र स्त्रीप्रत्यय अन्तरङ्गात् पूर्वं समासो भवति। यदा स्त्रीप्रत्ययः उत्पद्यते तदा स्त्रीप्रत्ययचानुपसर्जनेतादिपरिभाषायां प्रवृत्तायामपि दोषो नास्ति इत्यभिप्रायेण एवं समाधानम् उक्तम्। इतः परं विषयः पूर्वं प्रातः मया अयम् अंशः न योजितः। किं कः अंशः? स्त्रीप्रत्ययः यद्यपि श्रूयते कुत्र कुमारी इति, सः स्त्रीप्रत्ययः विशिष्टान्नोत्पन्नः, केवलं कुमारी शब्दादेव उत्पन्नः। प्रत्ययीकरण स्त्रीप्रत्ययचानुपसर्जनेन इति पूर्वपक्षोक्तरीत्या निषेधः स्वीक्रियते चेदपि साधारणतया प्रवर्तते इति स्वीक्रियते चेदपि अयं स्त्रीप्रत्ययः विशिष्टान्नैव उत्पन्नः इति कृत्वा सः निषेधः तत्रैव यत्र विशिष्टान् स्त्रीप्रत्ययः उत्पद्यते।
अत्र तु विशिष्टात् स्त्रीप्रत्ययः नोत्पन्नः इति कृत्वा अतः सामान्यतः प्रत्ययग्रहणपरिभाषैव प्रवर्तते। प्रत्ययग्रहणपरिभाषायां प्रवृत्तायाम् अयं प्रत्ययान्तो न भवति, प्रत्ययान्तत्वाभावे पूर्वसूत्रेणैव सिद्ध्यति इति ग्रन्थः योजनीयः। नन्वेवमपि असमर्थसमासे दशदाडिमादिवत् अनर्थके विध्यर्थमस्तीति वाच्यम्। नियमभङ्गवादी विध्यर्थत्वमेव शङ्कते इति पूर्वं चिन्तितं, सः पुनः विध्यर्थत्वम् आशङ्कते पूर्वपक्षी। असमर्थसमासः अस्ति। दशदाडिमानि षडपूपाः इत्यादि पदानां सर्वेषाम् अर्थो वर्तते, पदार्थाश्च प्रसिद्ध्यन्ति चेदपि तत्र परस्परमन्वयो नास्ति इत्यभिप्रायेण सः अर्थवतः समुदायो वर्तते चेदपि अर्थवान् समुदायो नास्ति। अतः अवगम अर्थवतां समुदायः सः, परन्तु अर्थवान् समुदायो नास्ति इति तत्र। अतः यतः अर्थवान् समुदायो नास्ति तस्यापि प्रातिपदिकसंज्ञा न सिद्ध्यति, अग्रे स्वयं वक्ष्यति। इदानीम् अर्थवतां समुदायस्यापि प्रातिपदिकसंज्ञा यथा नेष्यते, परन्तु तत्र कुतः सः अर्थवान् समुदायः कुतो नास्ति? पदानाम् अर्थाः सन्ति चेत् समुदायस्य कुतो अर्थो नास्ति? परस्परमन्वयाभावात् पदानां प्रत्येकम् अर्थवत्तायास्तत्वेपि आकाङ्क्षादिकं नास्ति इति कृत्वा समुदायः अर्थवान् नास्ति इति उच्यते। अतः तत्र अर्थवच्छब्दस्वरूपं न विशिष्टम् अर्थवच्छब्दस्वरूपं न भवति इत्यभिप्रायेण पूर्वसूत्रेण समासः न प्रातिपदिकसंज्ञा न कृता। तर्हि असमर्थसमासोऽपि तादृश एव। असमर्थसमासेऽपि असूर्यशब्दः अस्ति। असमर्थसमासः असूर्यं पश्याः, सूर्यं न पश्यन्ति इति असूर्यं पश्याः राजदाराः। सूर्यं न इत्यत्र सूर्यशब्दः कुत्र अन्वेति? समासः ययोः पदयोः क्रियते तयोः खलु सामर्थ्य परस्परमन्वयः अपेक्षते। असमर्थसमासे अत्र नै सूर्यशब्दः इति द्वौ स्तः, परन्तु नै इति नै इत्यस्य सूर्यशब्दार्थे अन्वयो नास्ति, दर्शनक्रियायाम् अन्वयः वर्तते इति कृत्वा ययोः पदयोः नै एवं ययोः पदयोः समासो नास्ति, तयोः पदयोस्तु अन्वयोऽपि नास्ति। यथा अर्थवतां समुदायस्यापि अर्थवत्वं नास्ति इति कृत्वा तत्र प्रातिपदिकसंज्ञा वारिता, असमर्थसमासेऽपि प्रातिपदिकसंज्ञा न स्यात्। तथा तत्रापि शब्दानाम् अर्थवत्तायाः सत्त्वेपि परस्परम् आकाङ्क्षा नास्ति इति उभयोस्तमम्। परस्परम् अतएव खलु असमर्थसमासः। असामर्थ्यं कीदृशं? परस्परमन्वयाभावः एव खलु। अतः अत्र चेत् समाससंज्ञा प्रातिपदिकसंज्ञा नेष्यते, असमर्थसमासे कथं तत् सम्मतं भवताम् इति अयं समीचीनः प्रश्नः, मूलकार एव पृच्छति। ननु नन्वेवमपि असमर्थसमासे दशदाडिमादिवत् तेन इदं सिद्धवत् कृत्य उक्तं। दशदाडिमानि षडपूपाः इति अर्थवतां समुदायस्य अर्थवत्वाभावात् प्रातिपदिकसंज्ञा यथा वा नेष्यते, तद्वदत्रापि प्रातिपदिकसंज्ञा न स्यात् इत्यनर्थके। अतः इदानीम् असूर्यम् इत्यादि शब्देषु अर्थवत्वं नास्ति इति कृत्वा पूर्वसूत्रेण प्रातिपदिकसंज्ञायाम् अप्राप्तायाम् अनेन सूत्रेण समासस्य समर्थसमासस्य तु पूर्वसूत्रेणैव सिद्धं। तर्हि समासग्रहणं किमर्थं? परिशेषात् असमर्थसमासपरं भवतु इति शङ्कितुः आशयः। समाधानं वदति, अवगतं वा? असमर्थसमासपरम् इति तत्र विध्यर्थमस्ति चेत् न अर्थवदित्यस्य अनुवृत्तेरुक्तत्वात् तथा। तर्हि पृष्टुः आशयः कः? अर्थवत्पदस्य अनुवृत्तिर्मास्तु इति। अनुवृत्तिर्मास्तु न अस्तु इति मम अस्ति किमस्ति? यत्र स्वरितत्वप्रतिज्ञानमस्ति तत्र अनुवर्तते एव। अर्थवत्पदे पूर्वसूत्रे स्वरितत्वप्रतिज्ञानं वर्तते, किञ्च तस्मिन् सूत्रे तस्य प्रयोजनं च नास्ति। ग्रन्थकर्तृरीत्या उत्तरसूत्रार्थमेव तद् वक्तव्यम्, अशः तस्य प्रयोजनं वक्तव्यम् इति कृत्वा अस्मिन्नपि सूत्रे अर्थवत्पदमनुवर्तते, प्रत्येकं सम्बध्यते। समासः अर्थवान् इत्येव अर्थः परिवस्यति। अत्र तु समासस्य अर्थवत्वं नास्ति इति क्लेशः आगतः।
पंक्तिं पठन्तु। इदानीं कथं तर्हि विध्यर्थमस्ति चेन्न अर्थवदित्यस्य अनुवृत्तेरुक्तत्वात्। अत्र अर्थवदिति अनुवर्तते इत्युक्तम्। अर्थवदिति अनुवर्तते चेत् अर्थवत् समुदायः एव अपेक्षते। अर्थवत् तर्हि पुनः क्लेशः आगतः। अर्थवदित्यनुवृत्त्या एव दशदाडिमानि षडपूपाः इत्यस्य वारणं जातं चेत् तद्वदत्रापि वारणं स्यात्। परन्तु विशेषकः दशदाडिमानि षडपूपाः इति अनर्थसमुदायस्य मम प्रातिपदिकसंज्ञा नेष्यते, असूर्यम् इत्यस्य तु प्रातिपदिकसंज्ञा इष्यते। उभयोस्तु समत्वमेव अस्ति। सूत्रे अर्थवत्पदं च अनुवृत्तम्। अर्थवत्पदम् अनुवृत्तमिति कृत्वा समासे एव अन्वयः कर्तव्यः। समासो नाम विशिष्टः समूहरूपः। स च अर्थवान् भवेत्। स च अर्थवान्। अत्र असमर्थसमासे सः अर्थवान् नास्ति। अर्थवान् नाम परस्परम् आकाङ्क्षादिमत्वं तन्नास्ति इति कृत्वा असमर्थसमासे भवतां प्रातिपदिकसंज्ञा न स्यात्। उभयसूत्रेणापि न, सूत्रद्वयेनापि न प्राप्तं खलु इत्युक्तौ। कथं तर्हि असमर्थसमासे संज्ञा इति चेत् धर्मिग्राहकमानादेवेति गृहाण। सत्यम्। अत्र असमर्थसमासे असूर्यं पश्याः इत्यादि स्थलेषु नापि पूर्वसूत्रेण नापि उत्तरसूत्रेण अपि तु धर्मिग्राहकमानात्। धर्मिग्राहकमानात् इत्यस्य कः अर्थः? अत्र कः धर्मः विधीयते? प्रातिपदिकसंज्ञा विधीयते इति कृत्वा अत्र धर्मशब्देन प्रातिपदिकसंज्ञा ग्राह्या। तद्वान् कः प्रातिपदिकसंज्ञा यस्य भवति सः असमर्थसमासः। तद्धर्मी। धर्मिग्राहकं किं? सूत्रम्। असूर्यललाटयोः दृशितपोः इति एकं सूत्रम्। तत्र तेन सूत्रेण पाणिनिना भगवता असूर्यशब्दे उपपदे इदं मुख्यम्। असूर्यशब्दे उपपदे दृशधातोः खस् प्रत्ययः इति विदधाति पाणिनिः भगवान् सूत्रकारः। असूर्यशब्दे उपपदे इत्युक्तं। तत्र उपपदमस्ति। अस्माकं मते पदं नाम किं? सुप्तिङन्तं पदं। सुप्तिङन्तं सुप्रत्ययः कस्मात् उत्पद्यते? सत्यां प्रातिपदिकसंज्ञायामेव सुबुत्पत्तिः। सुबुत्पत्तौ सत्यामेव पदत्वं। पदत्वे एव उपपदत्वम् इति स्थितौ असूर्यशब्दे उपपदे दृशधातोः खस् प्रत्ययो भवति इति सूत्रेण उच्यते। असूर्यशब्दस्य उपपदत्वमेव कथम्? इदानीं क्लेशः कः आगतः? तस्य प्रातिपदिकत्वमेव सूर्यं न पश्यन्ति इति सूर्यशब्दार्थः यः सः सूर्यं न पश्यन्ति नयर्थः यः अभावः सः दर्शनक्रियायाम् अन्वेति, सूर्यपदार्थे नान्वेति इति कृत्वा एव खलु अत्र आकाङ्क्षा परस्परम् आकाङ्क्षा नास्ति इति वारितं। परन्तु तस्य उपपदत्वं सूत्रकारः वदति। तत्रोपपदं सप्तमीस्थम् इत्यस्मिन् अधिकारे इदं सूत्रं पठितं वर्तते। यतः इदं सूत्रम् उपपदाधिकारे पठितम्, उपपदत्वं च पदत्वं विना अनुपपन्नं, पदत्वं च प्रातिपदिकत्वं विना अनुपपन्नम् इत्यरीत्या इदमेव धर्मिग्राहकमानं। खस् प्रत्ययविधायकं ग्राहकं किं? सूत्रं। तत्र धर्मी असूर्यशब्दः। तत्र विद्यमानः धर्मः प्रातिपदिकत्वं। धर्मः नाम प्रातिपदिकत्वं। तादृशधर्मवान् असूर्यशब्दः तस्य उपपदसंज्ञा, तस्य च ग्राहकं सूत्रं, ग्राहकं मानं सूत्रं। धर्मिग्राहकमानान् नाम असूर्यललाटयोर्दृशितपगः इति सूत्रप्रामाण्येनैव अत्र प्रातिपदिकसंज्ञा साक्षात् कर्तुं शक्यते। इदानीम् अत्र अर्थवत्सूत्रस्य वा कृत्तधितसमासाश्च इति सूत्रस्य सञ्चारस्य अत्र अपेक्षा नास्ति। धर्मिग्राहकमानादेव इति गृहाण। असूर्यललाटयोरित्यनेन हि असूर्यशब्दे उपपदे खस् प्रत्ययो विधीयते। अनचीत्यस्य कः क्लेशः? अचिपरे न भवति। यत्र एकं सूत्रं गृहीतम् इदं धर्मिग्राहकमानं भवति चेत् तद् धर्मिग्राहकमानं न भवति वा? इतोपि सुलभं खलु। यत्र सूत्रकार एव साक्षात् अनचीति निर्देशं करोति, सप्तमी विभक्ति प्रयोगं करोति इति कृत्वा एतादृश एकः असमर्थसमासः इति किमर्थं स्वीक्रियते? सर्वेषु असमर्थसमासेषु इयमेव व्यवस्था। समर्थसमासेष्वेव समासग्रहणेन व्यावृत्ति। अर्थवत् सूत्रेण समासे
पूर्वसूत्रेण खलु प्रातिपदिकसंज्ञा विधीयते। कस्य कीदृशस्य समासस्य पूर्वसूत्रेण प्रातिपदिकसंज्ञा? समर्थसमासस्यैव। असमर्थसमासस्य सर्वस्यापि धर्मिग्राहकमानात्। यत्र यत्र असमर्थसमासं करोति अनचि इति, अनचि इति तदेव धर्मिग्राहकमानम्। यतः अनचि इति सप्तमी श्रूयते, सप्तमी च प्रातिपदिकं विना अनुपपन्नं, प्रातिपदिकत्वं विना अनुपपन्नम् इति कृत्वा तत्र धर्मिग्राहकमानमेव। तथा मानम् अन्यत् परिवर्तनम्। अत्र उपपदत्वम् उक्तं, तत्र तु सप्तमी श्रवणं कल्पयन्। सप्तमी तु प्रातिपदिकत्वं विना अनुपपन्नम् इति कृत्वा यत्र यत्र असामर्थ्यं वक्तव्यम्, असामर्थ्यं वक्तव्यं तत्र सर्वत्रापि धर्मिग्राहकमानादेव। असूर्यललाटयोरित्यनेन हि असूर्यशब्दे उपपदे खश् विधीयते। अतएव शंका कथं तर्हि असमर्थसमासे संज्ञा इति पृष्टम्। ज्ञापकं सर्वेषु सूत्रेषु ज्ञापकं कल्पनीयं नास्ति। ज्ञापकं सजातीयविषयं, ज्ञापकं सामान्यापेक्षं, ज्ञापकं विशेषापेक्षम् इति। असमर्थसमासे सर्वत्र इयमेव गतिः इति कल्पयितुं शक्यते असति बाधके। धर्मिग्राहकमानादेवेति गृहाण। असूर्यललाटयोः इत्यनेन हि असूर्यशब्दे उपपदे खश् विधीयते। उप उच्चारितं पदम् उपपदम्। तर्हि कश्चन बुद्धिमान् पृच्छेत्, पदमन्यत् उपपदमन्यत्, देवः अन्यः सः देवः अन्यः खलु। देवस्तु भगवान्, सः देवस्तु तेषां पञ्चसु अन्यः, पाण्डवेषु अन्यतमः इति कृत्वा पदमन्यत् उपपदमन्यत्। देवः अर्धं नाम अस्ति इति कृत्वा सः देवः भगवान् देवो न जातः खलु। अतः यद्यपि अर्धं स्वीकुर्वन्ति, नामैकदेशग्रहणे नामग्रहणम् इति, इदं सर्वत्र नास्ति। देवः इत्युक्तौ सः देवो न याति खलु। तत्र व्यवहारः मुख्यः। लोकव्यवहारः यथा अस्ति तथा स्वीकर्तव्यं। पदमन्यत् उपपदमन्यत् इति कश्चित् ब्रूयात्। उपपदे इदं कुत्र लभ्यते? समासे पूर्वपदम् उत्तरपदम् इत्यस्ति। उत्तरपदं तत्र पूर्वपदम् उत्तरपदं नाम किम्? समासे चरमावयवे रूढः उत्तरपदं। तत्पदं तत्र रूढम्। अतएव गतिकारकोपपदानां गृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इत्यत्र यत्र सुबुत्पत्तेः प्राक् कृदन्तेन समासः क्रियते तदपि उत्तरपदमिति व्यवह्रियते। केवल कृदन्तु अपि अस्माभिः किं पदत्वेन उत्तरपद केवलं पदं न भवति, तद् उत्तरपदं भवितुमर्हति। उत्तरपदं नाम समास उत्तरभागः इत्यर्थः। तत् पारिभाषिकम् इति। परन्तु अत्र तथा नास्ति। तत्र तु प्रयोजनं वर्तते। किं कौम्भकारिः इति यथा स्यात्, कुम्भकारेयः इति न स्यात् इत्यादि लक्ष्यानुसारेण तत्र तु पारिभाषिक उत्तरपदं नाम पारिभाषिकमेव स्वीकर्तव्यं, पदमिति निर्बन्धो नास्ति इति तत्र व्यवस्थापनम्। अत्र तु तथा पदशब्देन इदमेव प्रातरपि उक्तं, किं तद् कृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति परिभाषा। यदा वयं पदशब्दं शृणुमः, शास्त्रं यथा संस्करोति, लोके शक्तं पदम् इति भवति चेदपि झटिति वैयाकरणस्य पदशब्देन कस्य उपस्थितिः कर्तव्या? सुप्तिङन्तं पदमेव। अन्यथा अत्यन्तं पदार्थः इति एकः शब्दः अस्ति। पदार्थः इति तत्र पदशब्दस्य सुबन्तमिति न अर्थः। लोके पदार्थः पदार्थः इत्युच्यन्ते। पदं नाम वस्तुपरं तत्। यद्यपि लोके पदशब्दः वस्तुपरतैव प्रसिद्धः, अत्यन्तं प्रसिद्धः। पदार्थशब्दापेक्षया सुप्तिङन्तं परम् इति सूत्रं प्रसिद्धं वा? पदार्थस्तु अत्यन्तं लोके यः शास्त्रं न जानाति, पामरो वा भवतु विद्वान् वा भवतु, पदार्थशब्दं सर्वे प्रयुञ्जते। परन्तु अतः पदशब्दः वस्तुतः कुत्र प्रसिद्धः? केवलं वस्तुन्येव प्रसिद्धः। परन्तु अस्माभिः तन्न स्वीक्रियते। किमर्थं? कृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति इदं प्रकरणं प्रतिबन्धकमस्ति। अस्मिन् प्रकरणे इदमेव स्वीकर्तव्यमिति शास्त्रकारः यदा शिक्षयति, अवश्यं पदशब्देन सुबन्तमेव उपस्थितं भवति। अतः उपपदम् इत्यत्रापि प्रथमं मम पदमेव उपस्थितं भवति। तत्र बाधे हेतुः अन्वेषणीयः। तदर्थम् अन्यदुदाहरणम् अपेक्षते चेत् सप्तमी श्रूयते। यत्र सप्तमी श्रूयते कदाचित् विहितविशेषणं कदाचित् परविशेषणम् इति वदन्ति। किं मुख्यम् अस्माकं? कदाचित् विहितसप्तमी कदाचित् परसप्तमी इति। उभयोर्मध्ये किं मुख्यं?
परसप्तमी एव मुख्या कुतः यदा सप्तमी श्रुता तस्मिन्निति निर्दिष्टे पूर्वस्य इति नियमनं करोति। अतः मम सप्तमी श्रवणमात्रेण कस्य अर्थस्य उपस्थितिर्भवति? परे तस्मिन् अजव्यविहितम् अचि परे इत्यर्थ एव मनसि बुद्धौ आगच्छति। प्रथमं तदागच्छति। तन्नास्ति इति वक्तुं व्याख्यानमपेक्षते, परे इति वक्तुं व्याख्यानं नापेक्षते। कुतः? तत्र मैण्ड् सेट्टिङ्ग् अस्य यत् सिस्टम् इत्यस्य डिफाल्ट् एव तथा अस्ति। इदानीं फोन् मध्ये किञ्चित् डिफाल्ट् सेट्टिङ्ग् भवति खलु, सूत्राणां डिफाल्ट् सेट्टिङ्ग् एव तथा कृतवान् सूत्रकारः। सप्तमी श्रवणमात्रेण तस्मिन् निर्दिष्टे पूर्वस्य इत्यस्य अप्लै कर्तव्यमेव। यदा न क्रियते तदा एव भवता अन्वेषणं कर्तव्यम्। यदा इदत् परे इति वक्तुं कर्तुं भवताम् अन्वेषणं नापेक्षते इति शास्त्रीयस्थितिः। तद्वत् अत्रापि उपोच्चारितं पदं पदशब्दम् अत्र बाधकं किमपि नास्ति इति कृत्वा अत्र पदशब्देन अस्माभिः किं ग्राह्यं? सुबन्तमेव ग्राह्यं। तच्च सुबन्तत्वं सुप्रत्ययं विना नोपपन्नं, सुप्रत्ययश्च प्रातिपदिकत्वं विना नोपपन्नं, प्रातिपदिकत्वम् अर्थवत्वाभावेन उपपन्नम् इति चेत् अत्र अर्थवत् एकं त्यक्तव्यमेव, अर्थवत्वं त्यज्यते। एतद् असमर्थसमासे अपेक्षित अर्थवत् ताभ्यां सूत्राभ्यां मया अर्थ प्रातिपदिकसंज्ञा न क्रियते, अपि तु विलक्षणस्य स्वयं धर्मिग्राहकमानादेव। अतएव च शब्दस्यापि बलं न दत्तम्। यद्यपि कृत्तद्धितसमासाश्च इति चकारेण अनुक्तसमुच्चयार्थः इति उच्यते, परन्तु तत्रापि इदं नोक्तम्। कुतः? अनुक्तसमुच्चय चकारः यदा अनुक्तसमुच्चयः इदं सूत्रकारेण उक्तं खलु, अनुक्तसमुच्चये इदं नायाति। केनापि प्रमाणेन न लभ्यते चेदेव चकारेण स्वीकर्तव्यम्। धर्मिग्राहकमानादेव यत्र सिद्ध्यति सः अर्थः चकारेण, सः अनुक्तो नास्ति उक्त एव इति कृत्वा, अनुक्तो नास्ति इति कृत्वा चकारेणापि अयमर्थः न कल्पनीयः। असूर्यललाटयोरित्यनेन हि असूर्यशब्दे उपपदे खश् प्रत्ययो विधीयते। उपोच्चारितं पदम् उपपदम् एवं पदञ्च सुप्तिङन्तम् इति। अतः अत्र धर्मिग्राहकमानं स्वयमेव मूलकारेणैव प्रदर्शितम्। प्रथमं मूलमेव पठनीयम् इति चिन्तितं खलु, अतः मूलं पठामः, मनोरमां समापयामः। नियमशरीरमाः कौमुदीका यत्र संघाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न तस्य चेत् भवति तर्हि समासस्य। प्रायः कौमुदीपुस्तकेषु उत्तरस्तु प्रत्ययो न इति न लभ्यते, तदेव मूले न भवेदित्येव मनोरमा ग्रन्थेन प्रतीयते। अतः इतोपि योजनीयम् इति वदति। योजनीयम् इति वदनेन स्वरचित कौमुदी ग्रन्थे तादृशपङ्क्तिर्नास्ति इति अवगम्यते। यदि पङ्क्तिरस्ति तस्य विवरणं कुर्यात्, इदं योज्यताम् इति न ब्रूयात्। अतः अत्र मनोरमा ग्रन्थेन अद्यतन कौमुदी पुस्तकेषु तदपि वाक्यं योजयित्वैव प्रकाशयन्ति, परन्तु ग्रन्थानुसारेण मूलस्य आशयः व्याख्यानात् खलु अवगन्तव्यं। कीदृशी पङ्क्तिरस्ति प्रतीकात् अवगम्यते। पूर्वभागः इत्युपलक्षणम्। यदि पूर्वभागः उत्तरस्तु प्रत्ययो न इति ब्रूयात्, उपलक्षणम् इति न ब्रूयात्, तदा कौमुद्यां कीदृशं वाक्यं भवेत्? यत्र संघाते पूर्वभागः पदं तस्य चेत् भवति तर्हि समासस्यैव इति कौमुद्याम् अभिमतं वाक्यं। तस्यैव उपलक्षणतया पूर्वभागः इत्युपलक्षणम् उत्तरस्तु प्रत्ययो न इत्यपि बोध्यम्। किमर्थमिदं वक्तव्यं? प्रथमं नास्ति ततो इदं किमर्थं वक्तव्यं? यत्र संघाते पूर्वभागः पदम् अत्र अंशद्वयं साधनीयम्। इदं नियमशरीरम् इत्युच्यते। इदं नियमशरीरं कथं सिद्धम्? अनेन नियमशरीरेण व्यावर्त्यं किं? नियमेन नियम्याः के? नियमेन नियमनं कर्तव्यं। नियम्यं किं? फलं किम् इति अंशत्रयम् अत्र आलोचनीयम्। नियमशरीरं किं? यत्र संघाते पूर्वो भागः पदम् उत्तरस्तु प्रत्ययो न इति स्वीकुर्मः। उत्तरस्तु प्रत्ययो न इति तस्य चेत् भवति तर्हि समासस्यैव। अत्रापि धर्मिग्राहकमानमेव स्वीकरोति। समासपदं समासे सर्वत्रापि प्रायः इति इदानीं नमस्कारणीयं स्वीकुर्मः। समासे सर्वत्र पूर्वभागः पदमेव भवति, उत्तरो भागः पदं नोक्तं। गतिकारकोपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति वर्तते इति कृत्वा उत्तरो भागः पदमेव भवेत् निर्बन्धो नास्ति, परन्तु पूर्वो भागः पदमेव इति कृत्वा समासेन खलु इदं समासग्रहणनियमार्थं समासः कीदृशः? यत्र संघाते पूर्वभागः पदं। समासः संघातरूपः, तस्मिन् संघाते अवश्यं पूर्वो भागः पदमेव भवति।
इति कृत्वा यत्र सङ्घाते पूर्वभागः पदं तादृशसमुदायस्य चेद्भवति तर्हि समासस्यैव इत्युक्तम्। यत्र सङ्घातनम् इदानीं रामो गच्छति इत्यस्मिन् वाक्ये यत्र सङ्घाते पूर्वभागः पदं वर्तते तादृशसमुदायस्य चेद्भवति तर्हि समासस्यैव इति नियमेन अस्यापि पूर्वभागस्य पदत्वेपि विशिष्टस्य समासत्वाभावात् किम् अत्र नियम्य इदमागतं नियमकोटिप्रविष्टौ नियमेन नियम्याः भवन्ति। एते नियम्याः नाम निषेधकोटौ आगच्छन्ति इत्यर्थः। अस्य नियमनं करोमि इत्युक्तौ तस्य निषेधं करोमि इत्येव खलु अन्ततः पर्यवस्यति। अतएव अग्रेपि आगमिष्यति। किं यत्र नियमनं क्रियते द्विधा, नियमो नाम निषेधो वा नियमो नाम विधिर्वा इति चिन्तनीयं। नियमो नाम उभयम् इति अस्य ग्रन्थो आशयः। नियमशास्त्राणां विधिमुखेन प्रवृत्तिः सामान्यशास्त्रतात्पर्यसङ्कोचकता इति वा भवतु, नियमशास्त्राणां निषेधमुखेन प्रवृत्तिः अत्यन्तं बलवत्ता वा इति। इदानीं यत्र नियमः क्रियते पञ्चभाष अस्माकं नियमः नाम ज्ञायते खलु। मीमांसकनियमापेक्षया अस्माकं नियमः विलक्षणः। सा प्रायः परिसङ्ख्यैव नियमशब्देन उच्यते। परिसङ्ख्या पदार्थं जानन्ति वा? नियमो वस्तुतः नियमविधिः नाम अस्माकं शास्त्रे यत्र यत्र नियमशब्देन व्यवह्रियते सः नियमः इतरेषां तन्त्रे परिसङ्ख्या इत्युच्यते। नियम उच्यते पञ्चनखा भक्ष्याः इत्युच्यते। नियमविधेः इतरव्यावृत्तो फलं न भवति। उदाहरणं वदामि, एकं मीमांसा उदाहरणं वदामि, तेन स्पष्टं भवति। अवघातविधिरस्ति, अवहननं कुर्यात्। तुषविमोकः, तत्र यागे पुरोडाशः इति आहुतिद्रव्यं भवति। तत्र पुरोडाशनिर्माणार्थं व्रीहयः अपेक्षन्ते। व्रीहिः खलु पुरोडाशं निर्मेयं। तत्र सतुषाः व्रीहयः अपेक्षन्ते। तत्र यदा अन्ननिर्माणं क्रियते तुषैः सह पुरोडाशनिर्माणं न भवति इति कृत्वा तत्र तुषाः ये सन्ति तेषां विमोचनं कर्तव्यं। तुषविमोकार्थम् अनेके उपायाः सन्ति। किं नखविदलनेनापि तुषविमोकः कर्तुं शक्यते, कुट्टनेनापि तुषविमोकः सम्पादयितुं शक्यते। अद्यतन मिशन् मध्ये स्थापयित्वा येन केनापि प्रकारेण तुषविमोकः सम्पादयितुं शक्यते चेत् एकस्याः क्रियायाः यत्र अनेकानि साधनानि भवन्ति, किम् एकस्याः क्रियायाः अनुष्ठानार्थम् अनेके उपायाः सन्ति चेदपि शास्त्रं किं करोति, अयमेव उपायः अनुसर्तव्यः इति यदा वदति सः नियमः इति उच्यते। तत्र अवहननमेव कुर्यात्, न विधजलनं। तर्हि इदमेव नियमनम्। एतादृशं नियमनम् अस्माकं नास्ति। तत्र विधिरेव, भवता अवहननमेव कर्तव्यं। कुतः अवहननं कर्तव्यं? यथा नखविदलने प्रवृत्तः पुरुषः विधिर्नामकः अप्राप्तांशः इत्यर्थः। यदा अहं नखविदलने नखैः तुषविमोकं करोमि तदा अवघातस्य अप्राप्तिरस्ति खलु। अप्राप्तिः इत्युच्यते। अप्राप्तिः नाम यदा अहम् एकस्याः क्रियायाः उपायत्रयं वर्तते इति चिन्त्यताम्। मया प्रथमे उपाये प्रवृत्ते द्वितीयः उपायः तदा न प्राप्तः खलु, तदा नानुष्ठीयते खलु। न प्राप्तो नाम नानुष्ठीयते इत्यर्थः। तदा तस्य अप्राप्तिरस्ति। यदा अहं नखविदलनेन नखैः तस्य तुषविमोकं तुषानां विदलनं करोमि तदा किम् अप्राप्तं वर्तते? अवघातः, कुट्टनादिकम् अप्राप्तं वर्तते। तादृश अप्राप्तस्यैव यद्यपि सः पक्षतया पाक्षिकतया प्राप्तः, नित्यतया न प्राप्तः। पाक्षिकतया प्राप्तं नित्यतया विदधाति। अवहननमेव कर्तव्यम्, अन्यन्न कर्तव्यम् इति। इदं कर्तव्यमेव इति उपदिश्यते। इतरं न कर्तव्यम् इत्यत्र तात्पर्यं नास्ति। इतरं न कर्तव्यम् इति तु न, इतरत् न कर्तव्यमेव, परन्तु इतरत् उभय अवहननं न स्वेच्छावतः सर्वे प्राप्ताः। सर्वेषु प्राप्तेषु एकस्य नियमनं क्रियते, सः नियमः इत्युच्यते। परिसंख्या नाम का? पञ्चनखा भक्ष्याः इति किञ्चित् भोक्तव्यं, किञ्चित् न भोक्तव्यम् इति वस्तु तत्र निर्दिश्यन्ते। नाम यदा क्षत्रियादीनां यदा ते मृगयां भवन्ति खलु, तेषां तु कार्यं तु मृगया नाम ज्ञायते खलु।
अटव्यां गत्वा तद् मृगया इत्युच्यते। मृगया इति आकारान्तः शब्दः। ये मृगयायां भवन्ति तदान्तु तत्र तु भोजनव्यवस्था न भवति इति कृत्वा तत्र यल्लब्धं तद् भोक्तव्यं। यदि कन्दमूलादिकं किञ्चित् मांसभक्षणमपि विहितमस्ति तत्र यत्किञ्चिन्न भक्षणीयं पञ्चनखाः ये एतान् मुक्त्वा गोधा बिल्ली इत्यादयः सन्ति खलु केचन पदार्थाः के पदार्थाः इति अस्माकं धर्मशास्त्रेण एव अवगच्छामः। तत्र अस्माकं किम् अपेक्षितं एते पञ्चपञ्चनखाः भक्ष्याः इत्युक्तम्। इदानीम् अत्र इदानीं भक्ष्याः इत्युक्तौ एते सर्वे अवश्यं भोजनीयाः इत्यर्थो वा भोक्तव्याः इत्यर्थो वा? यदि भवता भोजनं कर्तव्यं इतरेषां सर्वेषां त्यागे एव अस्ति तात्पर्यम्। इदं भोक्तव्यमिति कोऽपि निर्बन्धो नास्ति। तत्र यदि कन्दमूलादिकं लभ्यते अन्यथा भाग्यवशात् ओदनमेव लभ्यते तदेव भोक्तुं शक्यते। अवहननं तादृशं नास्ति, अवहननमेव कर्तव्यं। यत्र तत्रापि साधनत्रयस्य प्राप्तिरासीत् एकमेव साधनं नियमनं करोति इदमेव कर्तव्यम् इति। अत्र तु पञ्चपञ्चनखा भक्ष्याः इत्यत्र कीदृशी स्थितिः? यदि भवतां रागवशात् बुभुक्षावशात् बुभुक्षा जाता चेत् एते न भोक्तव्याः। पञ्चपञ्चनखाः अभक्ष्याः खलु? भक्ष्याः। एतदतिरिक्तानां सर्वेषाम् अभक्ष्याणां वारणं क्रियते। इमे भक्ष्याः इति नोच्यन्ते। एतेषां भक्षणे अभक्षणे पुण्यं नास्ति पापं नास्ति। अभक्ष्य निषिद्धाचरणे तु पापं भवति। इतरं व्यावृत्तावेव फलम्। एतत् पञ्चनखानां पञ्चानां भक्षणे विधिर्नास्ति। एवम् अस्माकं नियमसूत्राणि सर्वाण्यपि विधिसूत्रेणैव प्राप्ते। उदाहरणं किं वक्तव्यं? वान्तोयि या धातोस्तन्निमित्तस्यैव वान्तोयि प्रत्यये। वान्तोयि प्रत्यये वा भवतु, तदेव भवतु। वान्तोयि प्रत्यये इत्यस्यैव नियमः धातोस्तन्निमित्तस्यैव खलु? तत्र यत्र अस्माभिः सामान्यसूत्रेण एचोयवायवः तन्मतमस्तु। एचोयवायावः इत्यनेन विशेषः उच्यते। तदपि सौकर्यमस्तु। इतोपि सौकर्यं वक्तव्यं चेत् धातोस्तन्निमित्तस्यैव इति नियमनं तत् स्वीक्रियते, परन्तु तत् क्लिष्टं। तदपेक्षया सुलभं किं वदामि? इदमेव स्वीकुर्वन्तु, प्रकृतिमेव स्वीकुर्मः। अर्थवदधातुरप्रत्ययः प्रातिपदिकं कृत्तधितसमासाश्च इति। इदानीं समासस्य पूर्वसूत्रेणैव प्राप्तं खलु? पूर्वसूत्रेणैव अस्माकं प्रातिपदिकसंज्ञा प्राप्ता। तर्हि अनेन किं कर्तव्यं? वाक्यस्य वारणमेव अनेन कर्तव्यम्। इदानीं समासस्य प्राप्तमेव खलु? समासस्य कर्तव्यम् इति वक्तुं समासपदं नापेक्षते। समासपदं किमर्थं? वाक्यस्य मा भूतेन इदं किं जातं? परिसंख्याविधिरेव जाता। अस्माभिः परिसंख्यानियमयोः भेदः नाद्रियते। तत् किमर्थम् इत्युक्तौ अस्माकं नियमविधिः शास्त्रे नोपलभ्यते। तैः नियमविधेः अपूर्व परिसंख्याविधेश्च वैलक्षण्येन फले वैलक्षण्यं कल्पयन्ति। अस्माकं तादृशफलवैलक्षण्यस्वीकारे लक्ष्यसिद्धिः लक्ष्ये कोऽपि विशेषो नायात् इति कृत्वा उभयोः साङ्कर्यं स्वीकृत्य एव व्यवह्रियते। एकं सूत्रमस्ति क्रियासमभिहारे लोट् लोटो हिस्वोवाचकत्वयोः समुच्चयेन्यतरस्याम् इति अस्माकं सूत्रम्। अस्माकं तन्त्रेपि तद्वन्नियमः प्रसिद्ध्यति, परन्तु तत् विषयान्तरे अस्माकं कौमुद्यां लकारार्थप्रकरणे एकं सूत्रम् आगच्छति, समुच्चयेन्यतरस्याम् इति एकं सूत्रं। तत् सूत्रं नियमसूत्रं न परिसंख्यासूत्रम् इति बालमनोमाकारैः तत्त्वबोधिनीकारैश्च व्यवस्थाप्यते। सा कथा अन्या। प्रायः अस्माकं सर्वाण्यपि नियमसूत्राणि परिसंख्यासूत्राण्येव। अतः नियमशब्देन अतएव नियमशब्दे एव विलक्षणः अर्थः उक्तः। पाक्षिक अयोगव्यावृत्तिः इति नियमशब्दस्य अर्थो नोक्तः। नियमशब्दस्य कः अर्थः उक्तः? सिद्धौ सत्यारभ्यं सिद्धे सत्यारभ्यमणो विधिर्नियमः इत्युक्तं। न तु पाक्षिक अयोगव्यावृत्तिः इति इतरैः सर्वैः केवलं मीमांसकैर्न। एतादृश नियमशब्दस्य अर्थः मीमांसकाः एवमेव वदन्ति, वेदान्तिनः नियमशब्दस्य एवमेव अर्थं वदन्ति, नैयायिकाः अपि नियमशब्दस्य एवमेव अर्थं वदन्ति चेदपि अस्माकं तदर्थस्वीकारे प्रयोजनं नास्ति इति कृत्वा नियमशब्दस्य विलक्षण एव अर्थः उच्यते। किं तत्? यत् प्राप्तिपूर्वकः प्राप्तिपूर्वकः सिद्धे सत्यमारभ्यमणो विधिर्नियमाय भवति इति।
इदानीम् उत्तरस्तु प्रत्ययो न इत्यपि बोध्यम् अन्यथा जन्मवान् इत्यादौ संज्ञा न स्यात् सामान्यतः यत्र सङ्घात् कुतः समासग्रहणेन इदं ग्रन्थे कौमुद्यां किमर्थं न योजनीयम् अग्रे उपलक्षणते एव किमर्थमानेयम् इत्यत्र स्वारस्यं वर्तते किं स्वारस्यम् इत्युक्तौ नियमः नियमशरीरं यदा सम्पाद्यते समासेन खलु तत् साधनीयं समासेन तो अव्यभिचरितं किं सिद्धं पूर्वभागः पदं तावत् समासग्रहणेन इदानीं तावन्मात्रेण अर्थो न सिद्ध्यति चेदेव खलु भवता अग्रे तदर्थं प्रयासः कर्तव्यः सामान्यतः वाक्यवारणार्थं तु यत्र सङ्घाते पूर्वभागः पदमित्य वाक्यस्य वारणार्थमेव खलु भवन्तः समासग्रहणस्य नियमार्थतां वदन्ति तादृश वाक्यस्य वारणार्थं तु यत्र सङ्घाते पूर्वभागः पदम् इत्युच्यते तादृशसमुदायस्य चेत् भवति तर्हि समासस्यैव इति नियमः उच्यते नियमशरीरम् उच्यते चेदपि वाक्ये पूर्वभागः पदं भवति चेदपि सः समासरूपसमुदायो नास्ति इति कृत्वैव वारणं जातम् इति कृत्वा उत्तरस्तु प्रत्ययो न इति किमर्थं वक्तव्यम् इत्युक्तौ यद्यपि वाक्यवारणार्थं नापेक्षते चेदपि तद्धिते कश्चन दोषः स्यात् जन्मवान् इत्यादौ जन्म मधुप्रत्यये सति पूर्वस्य स्वादिष्वसर्वनामस्थाने इति सूत्रेण पदसंज्ञा भवति पदसंज्ञायां यत्र सङ्घाते पूर्वो भागः पदं तर्हि तादृशसमुदायस्य चेत् भवति तर्हि समासस्यैव इत्यनेन इति नियमशरीरात् इदं नियम्यकोटौ आगच्छति नियमनिषेधकोटौ आगच्छति इति कृत्वा जन्मवच्छब्दादपि प्रातिपदिकत्वं न स्यात् तथा यत्र सङ्घाते पूर्वभागः पदं नाम अत्र जन्मवान् इत्यत्र जन्मशब्दः जन्मन् शब्दः किं पदमेव तादृशसमुदायस्य चेत् भवति तर्हि समासस्यैव नायं समासः अपि तु तद्धितान्तः इति कृत्वा तद्धितान्तत्वात् अत्र प्रातिपदिकसंज्ञा न स्यात् नियमेन व्यावृत्तिः स्यात् नियम्ये आगच्छेत् इति कृत्वा अत्र प्रातिपदिकसंज्ञा तु इष्यते तदेव जन्मवान् इति श्रूयते तदर्थम् अत्र उत्तरस्तु प्रत्ययो न इत्यपि अंशः उपलक्षणया योजनीयः अयमपि अंशः समासादेव लभ्यते समासे कुत्रापि उत्तरपदं तु पदं न भवति प्रत्ययो न भवति समासस्य स्वरूपम् आलोच्यते यत्र सङ्घाते पूर्वभागः पदं भवति उत्तरोपि प्रत्ययः कदापि न भवति उत्तरश्चेत् प्रत्ययः सः समासो न स्यात् पदयोः खलु समासः इति कृत्वा यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न तादृशसमुदायस्य चेत् भवति तर्हि समासस्यैव इति नियमेन तत्र वाक्यस्य व्यावृत्तिर्जाता जन्मवान् इत्यादौ अतिव्याप्तिः अव्याप्तिः इति दोषद्वयं वारितम् वाक्ये अतिव्याप्तिर्नास्ति इदानीं जन्मवान् इत्यत्र अव्याप्तिरपि नास्ति जन्मवान् इत्यस्यापि प्रातिपदिकसंज्ञा सिद्ध्यति इति इदानीं का शङ्का स्यात् झटिति जन्मवान् इत्यस्य जन्मवान् इति तद्धितान्तं खलु कृत् तद्धितसमासाश्च इत्युच्यते उत्तरभाग यत्र पूर्वभाग उत्तरस्तु प्रत्ययो न इति नोच्यताम् जन्मवान् इत्यत्र नियमेन व्यावृत्तिर्भवति चेत् नियम्ये आगच्छति चेदपि तस्य तद्धितान्तता अस्ति स्पेशल् पर्मिशन् अस्ति तस्य स्पेशल् एण्ट्री भवितुमर्हति तद्धितान्तत्वात् तस्य भवतु तद्धितशब्दं स्वीकृत्य वदति तद्धितशब्दं स्वीकृत्य तद्धितान्तस्य प्रातिपदिकसंज्ञा इति विशिष्य विदधाति खलु तत्र प्रातिपदिकसंज्ञा भवतु इति पृष्टे तद्वदति तद्धितग्रहणस्य तु औपगवादौ कृतार्थत्वात् इदमपि विचित्रं तद्धितग्रहणस्य तु उपगुः किं चिन्तयन्ति अवगतं वा किं चिन्तयति भवतु उपगुः इत्यस्य औपगवः इत्यस्य जन्मवान् औपगवः इत्यपि तद्धितान्तं तत्र चरितार्थं चेत् जन्मवान् इत्यत्र तु किमर्थं न इदमपि तद्धितान्तं तदपि तद्धितान्तं चेत् एकत्र चारितार्थ्यं चेत् द्वितीयं लक्ष्यं त्यज्यते वा तथा त्यज्यते वा तर्हि जन्मवान् इत्यत्रैव चारितार्थ्यं वदा उपगुं त्यज औपगवं त्यज चेत् स्वारस्यमस्ति उपगुशब्दे अण् प्रत्ययः खलु जातः तद्धितप्रत्ययः कः अण् प्रत्यये सति पूर्वस्य भसंज्ञैव अस्ति औपगवः इत्यत्र यद्यपि सुबन्तात् तद्धितोत्पत्तिः जातं चेदपि प्रातिपदिकस्यैव उद्देश्यत्वमस्ति इति कृत्वा तत्र
तत्र उपगु यत्र सङ्घाते पूर्वो भागः पदम् इत्युक्तौ उपगुशब्देन तादृशं पदं स्वीकर्तुं न शक्यते। अण् प्रत्यये निरूपित भत्वमेव अस्ति। अण् प्रत्ययः अजादिप्रत्ययः खलु, अजादिप्रत्ययः अस्ति इति कृत्वा यचिभम् इत्यनेन उपगु इति सुबन्तस्य भसंज्ञा वर्तते। सुबन्तस्य भसंज्ञा कथम् इति तु शब्दरत्नादिषु अवगन्तव्यम्। अतः उपगु इति अण् प्रत्यये निरूपितं भत्वमस्ति। कस्य? उपगु इत्यस्य। अतः यत्र सङ्घाते पूर्वो भागः पदमित्युक्तौ इदं नायाति। जन्मवान् इत्यत्र तु स्वादिष्टसर्वनामस्थाने इति मधुप्रत्ययः, तस्मिन् परे पूर्वं पदत्वमस्ति इति कृत्वा एकस्य नियमविषयता अपरस्य नियमविषयता नास्ति। उपगवः इत्यत्र कोऽभिप्रायः? यत्र नियमविषयता नास्ति तत्र तद्धितान्तस्य प्रातिपदिकसंज्ञाया उक्ता सा चरितार्थः। इदानीं विवादस्थलम्। यत्र भवतां नियमः तद्धितग्रहणसामर्थ्यं कदा आयाति? यत्र यत्र तद्धितान्तस्य प्रातिपदिकसंज्ञा उच्यते तत्र सर्वत्रापि समासग्रहणकृतनियमोऽपि प्रवर्तते चेत् विरोधः स्यात्। अवगतं वा? जन्मवान् इतिवत् यत्र यत्र भवता तद्धितान्तत्वप्रयुक्त समासग्रहणकृतनियमेन व्यावृत्तिः प्रदर्श्यते तत्र सर्वत्रापि तद्धितान्तत्वप्रयुक्त प्रातिपदिकत्वमपि प्राप्नोति चेत् विरोधः स्यात्। मया तादृशं स्थलम् आनीयते। औपगवः इत्यत्र नियमस्य नियमशरीरमेव न प्रवर्तते। औपगवः इत्यत्र उपगु इत्यत्र यत्र सङ्घाते पूर्वो भागः पदमित्यंश एव नास्ति इति कृत्वा तत्र नियमस्य विषय एव नास्ति। यत्र नियमस्य विषयो नास्ति अपि तु केवलं प्रत्यान्तता वर्तते इति कृत्वा पूर्वसूत्रेण अप्राप्ते तत्र प्रातिपदिकसंज्ञाविधानेन इदं चरितार्थं जातं। कुत्र? कृत्तद्धितसमासाश्च इति सूत्रे तद्धितग्रहणम्। इदानीं तादृशं स्थलमस्ति। इदं किम्? औपगवः। इदं जन्मवान् इति। इदानीं मम सन्देहः, इदानीं समासग्रहणकृतनियमेन व्यावृत्तिं कृत्वा प्रातिपदिकसंज्ञा वारणीया वा तद्धितान्तत्वात् प्रातिपदिकसंज्ञा कर्तव्या वा इति। अत्र तु सामर्थ्यं कार्यं न करोति। सूत्रं व्यर्थम् तद्धितग्रहणं व्यर्थं तद्धितान्तग्रहणं व्यर्थम् इति वक्तुं न शक्यते। यत्र नियमस्य प्रवृत्तिर्नास्ति तत्र सूत्रं प्रवर्तयित्वा सूत्रस्य चारितार्थ्यं मया सम्पादितमस्ति इति कृत्वा इदानीम् उभयं कर्तव्यम्। अन्यत् अतः इदानीं किं स्यात्? यदि अस्मिन् नियमशरीरे उत्तरस्तु प्रत्ययो न इति नोच्येत तर्हि किं भवति इत्युक्तौ कृत् तद्धित समासाश्च इति सूत्रे तद्धितग्रहणापेक्षया सूत्रे समासपदं परं वर्तते इति कृत्वा परस्य प्राबल्यं स्यात्। परस्य प्राबल्येन नियम एव प्रवर्तेत। तर्हि तद्धिता जन्मवान् इत्यस्य तद्धिता प्रातिपदिकत्वं न स्यात्। ततः परस्य प्राबल्यं मा भूत् इत्येतदर्थम् उत्तरस्तु प्रत्ययो न इति योजनीयम्। अत्र परस्य प्राबल्यम् इत्यस्य यथा श्रुतार्थो न स्वीकर्तव्यः। शब्दरत्ने अस्य विषये विचारः प्रतिपाद्यते। कुतः? शब्दपरविप्रतिषेधः इत्युच्यते। एकमेव सूत्रं खलु, कृत् तद्धितसमासाश्च इत्यत्रैव यद्यपि शब्दपरविप्रतिषेधः अस्ति परन्तु तत् लक्ष्यानुसारेण लक्ष्यद्वारा स्वीकर्तव्यं। पट्टिपि किं पृच्छ्यते वा? न। जन्मवान् इत्यत्र प्रत्ययः अस्ति, अतः प्रत्ययान्तः तदादि प्रत्ययान्तः अयं शब्दः। अतः पूर्वमेव तस्य निराकरणं भवति चेत् अत्र किमर्थं नियमस्य तत्र विषयः आगच्छति? अस्माकं प्रातिपदिकसंज्ञा इष्यते खलु, तस्य प्रातिपदिकसंज्ञा इष्टा। तदर्थम् इदानीं क्लेशः कः? प्रातिपदिकस्य तत्र जन्मवान् इत्यत्र पूर्वसूत्रस्य विषयता नास्ति इति निर्विवादम्। अर्थवत् सूत्रेण तत्र प्रातिपदिकसंज्ञा न प्राप्नोति, सः प्रत्ययान्त एव। परन्तु मया सामान्यतः किम् आलोच्यते? जन्मवान् इति तद्धितान्तम्, तद्धितान्तत्वात् प्रातिपदिकसंज्ञा इति खलु तस्य स्पेशल् इति तद्धितान्त प्रत्ययान्तत्वेपि तद्धितान्तो भवति चेत् प्रातिपदिकसंज्ञा इति मया तत्रापि यदा भवन्तः तत्र जन्मवान् इत्यत्र तद्धितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञां कुर्वन्ति तत्र मया पूर्वपक्षिणा आपादनं कृतं। समासग्रहणकृतनियमेन तस्यापि व्यावृत्तिर्भवति
इति कृत्वा तद्धिदान्तत्वप्रयुक्तप्रातिपदिकसंज्ञापि न कर्तव्या खलु इति पृष्टं खलु। तद्धिदान्तत्वप्रयुक्तप्रातिपदिकसंज्ञा खलु वस्तुतः क्रियते, तदपि न कर्तव्यं। कुतो न कर्तव्यं? यत्र सङ्घाते पूर्वो भागः पदं तस्य चेत् भवति तर्हि समासस्यैव, अयं तु नायं समासः इति कृत्वा अत्र प्रातिपदिकसंज्ञा तद्धिदान्तत्वादपि कर्तुं न शक्यते इति पृष्टे, अतः अत्र नियमः यथा न प्रवर्तेत तथा कल्पनीयं। तदर्थं किं कृतम्? उत्तरस्तु प्रत्ययो न इति अंशः योजितः। नाम केवलम् आक्षेपाय इदम् उच्यते, अन्यथा तु यत्र सङ्घाते पूर्वभागः पदम् इत्यत्र एव पूर्वम् आशयस्तु स्पष्टः एव, नाम कीदृशः सङ्घातः अस्माभिः स्वीकर्तव्यः, नाम अप्रत्ययान्तः एव। न तथा सङ्घातेन तथा न अप्रत्ययान्तः इति न उक्तं खलु। सङ्घाते पूर्वो भागः पदमित्येव उक्तं, प्रत्ययान्तो न ग्राह्यः इति कुत्र उक्तं? यतोहि समासग्रहणं नियमार्थम् इति यत् उच्यते तेनैव पूर्वसूत्रादेव समासस्य तत्र प्रातिपदिकसंज्ञा सिद्धा एव। तर्हि पूर्वसूत्रादेव सिद्धा चेत् तर्हि पूर्वसूत्रे ये यानि विशेषणानि सन्ति तस्यैव विशेषणं खलु इदं। तथा मा आलोचयतु। यत्र सङ्घाते पूर्वो इदानीं समासेन नियमः कदा वक्तव्यः? नियमशरीरं किम् इति प्रष्टव्यं। नियमशरीरं किम् इति प्रष्टव्यं। नियमशरीरं किम् इत्युक्तौ समासे यादृशलक्षणानि दृश्यन्ते तादृशलक्षणानि अत्र आनेयानि। समासे कीदृशं लक्षणं दृश्यते? यत्र पूर्वभागः पदत्वेन दृश्यते इति स्वीकृत्य तावन्मात्रं मया स्वीकृतं। तावन्मात्रे स्वीकृते अत्र दोषः आगतः। भवदीयप्रश्नः समीचीनः, परन्तु तद्वारणार्थम् इदं न कृतं। भवता किं पृच्छ्यते? तत्र अप्रत्ययान्तः अस्ति, प्रत्ययान्तो तत्र प्रत्ययान्तस्य प्रातिपदिकसंज्ञा वारिता खलु इति। तत् सम्यक् मध्ये इदमपि आलोचयतु। प्रत्ययान्तत्वात् न प्राप्तं खलु, परन्तु इष्यते, तदर्थमेव खलु तद्धितग्रहणं कृतम्। अतः अत्र इष्टिः इष्यते इति सर्वसम्मतं। तदपेक्षया अंशः एकः अधिकः अस्ति। केवलम् अयं प्रत्ययान्तो न, अयं तद्धितप्रत्ययान्तः इति कृत्वा अस्य स्पेशल् ट्रीट्मेण्ट् अस्ति। अस्य प्रातिपदिकसंज्ञा इष्यते इति सर्वसम्मतं। केवलं पूर्वसूत्रविषयता इत्युच्यते चेत् अत्र प्रातिपदिकसंज्ञा नेष्यते इति स्यात्। न, प्रातिपदिकसंज्ञायां प्रत्ययान्तपर्यदासे प्राप्ते तद्धितग्रहणेन पुनः प्राप्ते पुनः प्राप्तस्यापि निषेधं शङ्कते। प्रथमसूत्रेण प्राप्त इदं प्रतिप्रसवः इत्युच्यते। प्रतिप्रसवस्तु निषेधस्य निषेधे प्रतिप्रसवः। पूर्वं तु इदानीं पूर्वं निषेधः अस्ति, अनन्तरं विधिः कृतः, पुनः निषेधं शङ्कते। पुनः निषेधे प्रथमेव पर्यवस्यते, परन्तु सः निषेधः अस्ति, तस्मात् अयं विलक्षणः निषेधः। अवगतं वा? प्रथमनिषेधस्य विधिः तस्य निषेधः जातः चेत् पर्यवसानं तद्वदेव भवेत्, परन्तु तृतीयनिषेधस्तु द्वितीयविधेः खलु। अतः सः भेदः अस्ति। तद्धितग्रहणस्य औपकवादो कृतार्थत्वात् पूर्वभागः पदमिति किम्? इदं किमर्थमुच्यते? नियमशरीरे समासे अनेके धर्माः सन्ति। अनेकेषु धर्मेषु पूर्वभागः पदमित्येव अंशः किमर्थं स्वीकृतः इत्युक्तौ अस्य असाधारणं प्रयोजनं वदन्ति। अर्थवत्सूत्रस्य किम् असाधारणं लक्ष्यं? प्रथमं पूर्वसूत्रस्य डित्था अव्युत्पन्नं प्रातिपदिकम् उच्यते खलु। तद्वत् बहुपटुशब्दोऽपि बहुपटुशब्दः पूर्वसूत्रस्य असाधारणलक्ष्येषु अन्यतमः। बहुपटुः पूर्वभागः पदमिति किं? बहुज् विशिष्टस्य प्रातिपदिकसंज्ञा यथा स्यात्। अत्र विभाषा बहुच् पुरस्तात् तु इत्यनेन बहुच् प्रत्ययः प्रकृतेः पूर्वं भवति। अयम् एक एव खलु प्रत्ययः तादृशः यः प्रकृतेः पूर्वं भवति, बहुपटुः। अत्र यत्र लक्षणे यत्र सङ्घाते पूर्वभागः पदम् इति नोच्येत, एवं केवलं तन्मात्रम् उच्यताम्। प्रश्नोऽपि स्वारसिकः। इदानीं भवता उपलक्षणमर्यादया किं स्वीकृतं? यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न इति द्वयमुक्तम्। अहं वदामि जन्मवानित्यादिसङ्ग्रहार्थं किं वक्तव्यम्? उत्तरस्तु प्रत्ययो न इति वक्तव्यं। तदेव केवलम् उच्यताम्। यत्र सङ्घाते उत्तरः प्रत्ययो न भवति तादृशसमुदायस्य चेत् भवति तर्हि समासस्यैव इत्युच्यताम्। यत्र सङ्घाते पूर्वभागः पदमिति इत्युच्यतां। गौरवं
कुतः इदानीं वाक्यस्यापि यत्र सङ्घाते उत्तरभागः पदं न भवति इत्येव केवलम् उच्यताम्। जन्मवान् इत्यादौ तत्र पदमस्ति इति कृत्वा तस्य व्यावृत्तिर्जाता, तस्य प्रातिपदिकसंज्ञा सिद्धा। वाक्यस्य व्यावृत्तिरपि जाता, वाक्यस्य उत्तरं केवलं प्रत्ययो न भवति। इदानीं वाक्यस्य व्यावृत्तिः तद्धितान्तस्य सङ्ग्रहश्च कर्तव्यः। तदर्थम् एकं पदं पर्याप्तं। यत्र सङ्घाते उत्तरो भागः पदं न भवति तादृशसमुदायस्य चेत् भवति तर्हि समासस्यैव इत्येव केवलम् उच्यताम्। तर्हि अपेक्षितप्रयोजनद्वयमपि सिद्ध्यति। भवतां वाक्ये व्यावृत्तिः तद्धितान्तस्य जन्मवान् इति सङ्ग्रहश्च इदं तेन एकेनैव पदेन गतं खलु। इदानीं यत्र सङ्घाते पूर्वभागः पदमिति अधिकम् एकम् अंशः योजनीयः। गौरवं गृहीतं वा? उत्तरपदेनैव यत्र सङ्घाते उत्तरो भागः पदं न भवति इत्येतावन्मात्रेणापि सर्वोऽपि अर्थः सिद्ध्यति खलु इति पृष्टे तत्र समाधानं वदति बहुज्विशिष्टस्य प्रातिपदिकसंज्ञा यथा स्यात्। कुत्र? उत्तरभागः यत्र पदं न भवति तत्र तु प्रत्ययो न भवति। पदं न, उत्तरो भागः यत्र प्रत्ययो न भवति इति नियमशरीरम् उच्यते। पदं न। जन्मवान् इत्यत्र उत्तरो भागः प्रत्ययो भवति इति कृत्वा तत्र नियम्यकोटोत्तः नागच्छति। तथा तेन उच्यते बहुपटुः बहुज्विशिष्टस्य प्रातिपदिकसंज्ञा यथा स्यात्। तेन बहुपटवः इत्यत्र प्रथमजसो लुकि बहुपटुशब्दस्य चित् स्वरे पुनर्जसि उपोत्तमोदात्तत्वं सिद्ध्यति इति। इदानीं बहुज्विशिष्टस्य प्रातिपदिकसंज्ञा इदं मुख्यं। यत्र सङ्घाते पूर्वभागः पदमिति नोच्येत यत्र उत्तरस्तु प्रत्ययो न भवति इति केवलम् उच्यते चेत् बहुपटुशब्दः यः सः पटुशब्दः यः वर्तते सः प्रत्ययो नास्ति। तादृशस्य समुदायस्य चेत् भवति तर्हि समासस्यैव। तर्हि बहुपटुशब्दस्य प्रातिपदिकसंज्ञा न स्यात्। किम् इदानीं नियमशरीरं किं? यत्र सङ्घाते उत्तरो भागः प्रत्ययो न भवति यत्र सङ्घाते पूर्वो भागः पदमिति नास्ति, यत्र सङ्घाते उत्तरो भागः पदं न भवति तादृशस्य समुदायस्य चेत् भवति तर्हि समासस्यैव इति नियमशरीरम् उच्यते चेत् बहुपटुशब्दे पटुशब्दः पदं न पटुशब्दः न प्रत्ययः अस्ति। यत्र सङ्घाते उत्तरो भागः पदं न भवति तादृशसमुदायस्य चेत् भवति तर्हि कस्य? समासस्य। नायं समासः, अयं तद्धितान्तोऽपि नास्ति तद्धितघटितः। बहुशब्दः प्रत्ययः इति कृत्वा समासो नास्ति। बहुच् प्रत्ययः इति कृत्वा नायं तद्धितान्तः अयं तद्धितान्तो नास्ति इति कृत्वा कृदन्तो नास्ति तद्धितान्तो नास्ति इति कृत्वा कृतद्धिताभ्यां प्रातिपदिकसंज्ञा न सिद्ध्यति। समासग्रहणकृतमेन व्यावृत्तिरपि जाता इति कृत्वा अत्र प्रातिपदिकसंज्ञा केनापि सूत्रेण न स्यात्। अत्र इष्यते च अर्थवत् सूत्रेण प्रातिपदिकसंज्ञा। पूर्वसूत्रोपात्तस्यैव खलु समासग्रहणकृतनियमेन व्यावृत्तिः क्रियते। इदमपि नियम्यकोटुः स्यात्, अस्य प्रातिपदिकसंज्ञा न स्यात्। अत्र प्रातिपदिकसंज्ञा सिद्ध्यर्थं किं कर्तव्यं? यत्र सङ्घाते पूर्वो भागः पदम्, अत्र पूर्वो भागः प्रत्ययः अस्ति। यत्र सङ्घाते पूर्वो भागः पदम् उत्तरस्तु प्रत्ययो न तस्य चेत् भवति तर्हि समासस्यैव इति कथनेन इदं नियम्यकोटो नागच्छति। इदम् अत्र निषेधकोटो इदं नागच्छति। यत्र सङ्घाते पूर्वभागः पदं वा नास्ति इति कृत्वा अस्य गणना न कर्तव्या। अतः अत्र निषेधो न जाति इति कृत्वा अर्थवत् सूत्रं स्वारसिकं समासग्रहणकृतनियमो नास्ति। बहुपटुशब्दः प्रत्यान्तो वा धातुभिन्नं वा धातुभिन्नमस्ति, प्रत्यान्तभिन्नमस्ति, प्रत्ययभिन्नं प्रत्यान्तभिन्नम् अर्थवत् शब्दस्वरूपं वर्तते इति कृत्वा पूर्वसूत्रेणैव अत्र प्रातिपदिकसंज्ञा स्वारसिकं सिद्ध्यति। अत एव पूर्वसूत्रस्य स्थलद्वयेव असाधारणं कृत्यं। डित्थडबित्थादि अव्युत्पन्नप्रातिपदिकेषु यदा रामादिशब्दाः अपि अव्युत्पन्नाः इति स्वीक्रियन्ते तदा अथवा एतादृश बहुपटुः इति शब्दः तस्य सूत्रस्य असाधारणं लक्ष्यं। तत्सूत्राभावे अत्र कुत्र अस्य सूत्रस्य प्रातिपदिकसंज्ञा न स्यात्, अस्य शब्दस्य प्रातिपदिकसंज्ञा न स्यात्। इदमपि स्पृज्यते। इदानीं कश्चित् पृच्छेत् बहुपटुशब्दस्य प्रातिपदिकत्वमेव मास्तु इति चेत् कश्चित् ब्रूयात्। तथा उच्यते तत्र बहुपटुशब्दः बहुच् प्रत्ययः चित् प्रत्ययः
यदा बहुच्प्रत्ययः चितः सप्रकृतिकः अन्त उदात्तः इति सूत्रेण चितः इति सूत्रेण सप्रकृतिकः अन्त उदात्तः बहुपटु इत्यत्र टु बहुपटु खलु तस्मात् उकारः किं जातः सप्रकृतिकः अन्तः उदात्तः उदात्तो अस्ति तस्मात् जस् प्रत्यय बहु पटु जस् बहुशब्दात् जस् प्रत्ययो न भवति लौकिकम् अलौकिकं विग्रहवाक्यं कथं बहु पटु जस् अत्र भ्रमादेव न वक्तव्यं राजन्यस् पुरुषः सु इति वद बहु जस् इति न वक्तव्यं बहुशब्द प्रत्यात् प्रत्ययो नोत्पद्यते खलु अतः बहु बहु पटु जस् इदानीं अस्माभिः तथितप्रत्ययः कृतः तथितप्रत्ययः इति कृत्वा वृत्तिरस्ति तत्र वृत्तिरस्ति इति कृत्वा किं जातं तथितान्तत्वात् तथित अत्र समास अर्थवत्सूत्रेण प्रातिपसंज्ञा कृता प्रातिपसंज्ञायां कृत पूर्वसूत्रेण एव प्रातिपसंज्ञा तथितान्तो नास्ति पूर्वसूत्रेण एव प्रातिपसंज्ञा कृता संज्ञां कृतायां प्रातिपदिकसंज्ञायां सुबोधादिप्रातिपदिकयोः इति सूत्रेण विभक्तेः लुग् जातः बहुपटु इति जातम् इदानीं विशिष्टाद्यस् प्रत्ययः जातः पूर्वम् उत्पन्नस्तु अवयशः विशिष्टाद्यस् प्रत्यये विभक्तिकार्येषु कृतेषु बहुपटवः इदानीं किं जातं सप्रकृतिकः अन्त उदात्तः इति कथनेन उकारः उदात्तः सन्धिकार्येषु उकारस्य बहु उपोत्तमं बहुपटवः इत्यत्र टकाराकारः मम उदात्तः अपेक्षते उत्तमम् अन्त्यं तस्य समीपे विद्यमानम् उपोत्तमं तस्य प्रयोगे बहुपटवः इत्यत्र उदात्तस्वरः अपेक्षते मम तत् कदा सिद्ध्यति इत्युक्तौ तस्य सप्रकृतिकः अन्त सप्रकृतिकत्वे एव तस्य प्रातिपदिकत्वमेव नास्ति चितः खलु तस्य बहुच् प्रत्ययस्य यद्यपि बहुपटुः इत्यत्र बहुच् प्रत्ययस्य प्रकृतिरस्ति पटुशब्दः इदानीं मम बहुपटु उकारस्य संज्ञा न उकारस्य उदात्तत्वं न बहुपटवः इत्यत्र टकाराकारः उदात्तः अपेक्षते तत् कथं सिद्ध्यति इत्युक्तौ सत्यां प्रातिपदिकसंज्ञायामेव सिद्ध्यति इति वदति बहुद्विशिष्टस्य प्रातिपदिकसंज्ञा यथा स्यात् तेन बहुपटवः इत्यत्र प्रथमजसो लुकि बहुपटुशब्दस्य चित् स्वरे प्रथमं जस् प्रत्ययस्य लुक् कर्तव्यः इदानीं तदेव बहुपटुशब्दस्य चित् स्वरे पुनर्जसि चितः सप्रकृतिकः अन्त उदात्तः इति बहुच् प्रत्ययः खलु सः चित् अस्ति इति कृत्वा तस्य सूत्रस्य कः अर्थः सप्रकृतिकः अन्त उदात्तः प्रकृतिविशिष्टः यः सः अन्तः उदात्तो भवति इति तावता तदर्थं प्रातिपदिकसंज्ञा नापेक्षते परन्तु मम बहुपटवः इत्यत्र सन्धिकार्यानन्तरं बहुपटो इत्यादिकं जसिचा इति गुणानन्तरं बहुपटवः इति यः यद्रूपं जातं टकाराकारः उदात्तः इति प्रसिद्धिरस्ति लोके तत् कथं जसेव नास्ति चेत् टकाराकारः उदात्तः जस् कदा भवति सत्यां प्रातिपदिकसंज्ञायां सत्यां जसि सति जसिचा इति गुणे अकारः सिद्ध्यति बहुपटवः इत्यत्र अवगतं वा सामान्यतः किं स्यात् यदि अस्य प्रातिपदिकसंज्ञा न स्यात् चेत् बहुपटु इति उकारस्य उदात्तत्वं स्यात् मम उकारस्य केवल उकारस्य उदात्तत्वं नापेक्षते बहुपटवः इत्यत्र टकाराकारस्य उदात्तता अपेक्षते तत् कथं सिद्ध्यति अस्य प्रातिपदिकसंज्ञायां सत्यां विभक्तौ उत्पन्नायां तत्प्रयुक्त गुणादिषु कृतेषु सन्धिकार्यादिषु कृतेषु अकारः आयाति बहुपटौ बहुपटवः इति जाते विभक्तिवशादेव खलु अस्य अकारः आयाति तस्य अकारस्य उपोत्तमोदात्तत्वं सत्यां प्रातिपदिकसंज्ञायामेव सिद्ध्यति इत्युक्त्वा अतः अस्य बहुपटुशब्दस्य प्रातिपदिकसंज्ञा कर्तव्या बहुपटवः इत्यत्र प्रथमजसो लुकि बहुपटुशब्दस्य चित्स्वरे पुनर्जसि उपोत्तमोदात्तत्वं सिद्ध्यति मध्ये अत्र यः समीचीनः विचारः शब्दरत्ने वर्तते तत् पुनः पठामः शब्दरत्नम् इदानीं न पठ्यते खलु अर्थवत्सूत्रस्य शब्दरत्नं पठितं वा अर्धं जातम् इदानीं मनोरमामेव केवलं मनोरमां पठन्ति यद्वा इदं वयं प्रथमं
मनोरमां समापयामः। इदं सूत्रं समाप्य पुनः एकवारम् आवृत्तिरपि भविष्यति, तदा शब्दरत्नं योजयित्वा आगच्छामः। तद् श्वः तस्य कोऽपि विशेषः नास्ति, अनेके अंशाः अस्माभिः चिन्तिताः। अद्यतनविषयः स्मर्यते चेत् शब्दरत्नम् एकघण्टाभ्यन्तरे समाप्यते। यद्वा प्रकृतिप्रत्ययभाव अनापन्नसङ्घातविषयकः नियमोऽस्तु। वस्तुतः शब्दरत्नसहितमेव पठनीयं चेत् इदानीम् अत्र अस्वारस्यं वक्तव्यं। द्वितीयनियमशरीरं वदति, मूलकार एव नियमशरीरं परिवर्तयति। पूर्वं नियमशरीरं कीदृशम् उक्तं? शरीरशब्दः पुंलिङ्गः नपुंसकलिङ्गश्च। नियमशरीरः इत्यपि वक्तुं शक्यते, नियमशरीरम् इत्यपि वक्तुं शक्यते। यथा लोके अधिकप्रयोगः यः अस्ति सः स्वीकर्तव्यः। सूत्रशब्दः अस्ति खलु, सूत्रः सूत्रं वर्तते, परन्तु सूत्रः इति वदन्ति चेत् इति पृच्छन्ति सर्वे। कुतः? सूत्रशब्दः नपुंसकलिङ्गे प्रसिद्धस्य निराकरणं तु न कर्तव्यं। देहः देहं, शरीरः शरीरं, सूत्रः सूत्रम् इति कोऽपि दोषो नास्ति, परन्तु तद् ज्ञात्वा कर्तव्यं। इदानीं नियमशरीरं परिवर्तयति। कुतः? यत्र पूर्वं नियमशरीरं कीदृशमासीत्? यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न इति। परन्तु एकत्र व्यभिचारः आयाति। यत्र समासे सर्वत्र पूर्वभागः पदमेव भवति चेत् तथा भवता वक्तुं शक्यते, अयं निर्बन्धो नास्ति। वृषणश्वस्वयोः इति एकं सूत्रं, वृषण् वसुः इति लक्ष्यं। वसुशब्दे परे वृषण् वसुः इति एकं लक्ष्यं। तस्मिन् लक्ष्ये वसुशब्दे परे वृषण् शब्दस्य किमुच्यते? भसंज्ञा उच्यते। अत्र समास एव, अत्र वृषण् वसुः इति समास एव, परन्तु वृषण् शब्दस्य तु वृषणश्वश्वयोः इत्यनेन भसंज्ञा विधीयते। इति कृत्वा समासे सर्वत्र पूर्वो भागः पदमेव भवति इति या व्याप्तिरुक्ता सा व्याप्तिः अत्र भग्ना। अतः समासे व्यभिचारार्थम् एकं स्थलं पर्याप्तम्। इदम् एकमेव खलु त्यज्यतामिति व्याप्तौ वक्तुं न शक्यते। नियमशरीरं यदा उच्यते व्याप्तिपुरस्सरं वक्तव्यं। सर्वत्र समासे पूर्वो भागः पदं भवति चेदेव तथा वक्तुं शक्यते। एकं स्थलं लब्धं चेदपि तथा वक्तुं न शक्यते। एकं स्थलं लब्धं वृषण् वसुः इत्यत्र किं पूर्वभागः पदं न भवति, सूत्रविशेषेण तस्य भसंज्ञा भवति। भसंज्ञा अस्ति इति कृत्वा यत्र सङ्घाते पूर्वभागः पदम् इति समासेन अयमर्थो न लभ्यते। धर्मिग्राहकमानादित्युक्तं समासपदेन एतादृशनियमशरीरं कल्पनीयं, परन्तु समासपदम् एतादृशनियमशरीरकल्पने सहायं न करोति। कुतः? कदा सहायं करोति? सर्वत्र समासे पूर्वो भागः पदं भवति चेत्। एकस्मिन् स्थले नास्ति इति कृत्वा इदानीं समासपदं तु अहम् एतादृशार्थस्वीकारे सहायं न करोमि इति सहायनिराकरणं यदि कुर्यात् तं तदा ब्रूयात् तर्हि नियमशरीरं परिवर्तयामि। प्रकृतिप्रत्ययभाव अनापन्नसङ्घातविषयकः नियमोऽस्तु। पूर्वदेव प्रकृतिप्रत्ययभाव अनापन्नसङ्घातस्य चेत् भवति तर्हि समासस्यैव न वाक्यस्य इति नियमशरीरं वर्तते। प्रकृतिप्रत्ययभाव अनापन्नस्य चेत् समुदायस्य भवति तर्हि समासरूपसमुदायस्यैव प्रातिपदिकसंज्ञा भवति, न तु वाक्यरूपसमुदायस्य इति नियमः। उच्यते अहं वदामि। प्रकृति इदानीं वाक्यं स्थलं तथैव समासस्य इष्यते, वाक्यस्य नेष्यते, तद्धितान्तस्य च इष्यते। इदं स्थलं क्लुप्तं, परन्तु नियमशरीरे एव शरीरे एव अस्माकं विप्रतिपत्तिः। तदर्थं किं? प्रकृतिप्रत्ययभाव अनापन्नम् इति। इदानीं जन्मवान् इत्यत्र प्रकृतिप्रत्ययभावापत्तिरस्ति वा अनापत्तिरस्ति वा? जन्मवान् इत्यत्र प्रकृतिप्रत्ययभावो वर्तते वा नास्ति वा? अतः प्रकृतिप्रत्ययभाव आपत्तिरेव अस्ति, भावापत्तिरेव अस्ति। नाम आपत्तिर्नाम अत्र स्थितिः। प्रकृतिप्रत्ययभाव एव वर्तते। वाक्ये रामो ग्रामं गच्छति इत्यस्मिन् वाक्ये अनापन्नमस्ति खलु। प्रकृतिप्रत्ययभावापत्तिरस्ति वा तत्र? वाक्यस्य नास्ति। प्रकृतिप्रत्ययभाव राजन्नस्पृशासु इति प्रकृतिप्रत्ययभावः वर्तते वा?
प्रकृतिप्रत्ययभावः इति कदा उच्यते यः प्रत्ययः यस्याः प्रकृतेर्विहितः सा खलु प्रकृतिप्रत्ययभावः इति। राजन्यस्पृशासु इत्यत्र प्रकृतिप्रत्ययभावापत्तिर्नास्ति इति कृत्वा प्रकृतिप्रत्ययभाव अनापन्नसङ्घातस्वरूपं तत्। वाक्यमपि प्रकृतिप्रत्ययभाव अनापन्नवाक्यस्वरूपं सङ्घातस्वरूपं तत्। जन्मवान् इति प्रकृतिप्रत्ययभावापन्नसङ्घातस्वरूपं तत् इति कृत्वा प्रकृतिप्रत्ययभाव अनापन्न सङ्घातस्य चेत् भवति तर्हि समासस्यैव। तेन वाक्यस्य वा वृत्तिर्जाता। जन्मवान् इत्यत्र तु प्रकृतिप्रत्ययभावापन्नरूपसङ्घातो वर्तते इति कृत्वा तत्र नियम्यकोटिप्रविष्टता नास्ति इति कृत्वा तत्र निषेधो नागच्छति इति कृत्वा तत्र प्रातिपदिकसंज्ञा सिद्ध्यति। अवगम्यते वा? प्रकृतिप्रत्ययभाव अनापत्तिः इति स्वीकर्तव्यम्। यत्र प्रकृतिप्रत्ययो नास्ति, प्रकृतिप्रत्ययविभागो नास्ति, प्रकृतिप्रत्ययभावो नास्ति इत्यर्थः। वाक्ये प्रकृतिप्रत्ययभावापन्नसङ्घातो नास्ति, समासेऽपि नास्ति। इदं वाक्यं समासश्च एकविधं जातम्। इदानीं समासेन वाक्यस्य व्यावृत्तिः क्रियते। जन्मवान् तु तादृशं नास्ति इति कृत्वा इदं तु समासात् तु इदं लभ्यते। समासे राजन्यस् पुरुषासु इति समासः अयमेव खलु समासः। अस्मात् समासात् धर्मी एवमेव ग्राहयति किं प्रकृतिप्रत्ययभाव अनापन्नसङ्घातस्वरूपं तत् समासो नाम कः इति पृष्टे अहं वदामि प्रकृतिप्रत्ययभाव अनापन्नसङ्घातस्वरूपम् इत्युक्तौ अत्र कापि प्रतिपत्तिर्नास्ति। पूर्वं समासो नाम कः इत्युक्तौ यत्र सङ्घाते पूर्वो भागः पदम् उत्तरस्तु प्रत्ययो न तादृशः कश्चन सङ्घातः इत्युक्तं। तादृशं वाक्यमपि भवति खलु इत्युक्तौ समासग्रहणेन निवारणं कृतम्। इदानीं वदामि प्रकृतिप्रत्ययभाव अनापन्न कश्चन सङ्घातः। तादृशसङ्घातः वाक्यमपि भवति समासोऽपि भवति चेत् तादृशसङ्घातस्य चेत् भवति तर्हि समासस्यैव न वाक्यस्य इति अत्र कोऽपि इदानीं वृषण्वसुः इत्यत्रापि क्लेशो नास्ति। पदत्वेन प्रकृतिप्रत्ययभाव वृषण्वसुः इत्यत्र प्रकृतिभसंज्ञा वर्तते चेदपि प्रकृतिप्रत्ययभावो नास्ति। तदपि इदं भसंज्ञकं तत् पदसंज्ञकं पदम् इति कृत्वा परस्परं पदसंज्ञा प्रकृतिप्रत्ययभावापत्तिर्नास्ति इति कृत्वा प्रकृतिप्रत्ययभाव अनापन्नसङ्घातस्वरूपं वृषण्वसुः इत्यत्रापि इति कृत्वा कुत्रापि दोषो नास्ति इति कृत्वा नियमशरीरं कौमुद्यपेक्षया विलक्षणार्थः वक्तव्यः खलु। अन्यथा कौमुदी प्रौढमनोरमा कथं भविष्यति? प्रकृतिप्रत्ययभाव अनापन्नसङ्घातविषयकः नियमोऽस्तु न च आद्यपक्षे। इदानीम् अतः वृषण्वसु स्वीकृत्य चिन्तितं, परन्तु अयं विचारः अत्र त्यक्तः। पुनः पूर्वपक्षे एव नाम पूर्वं यत्र सङ्घाते पूर्वभागः पदम् इति विचारः कृतः तत्रैव पुनः विचारं करोति। न च आद्यपक्षे राजपुरुषौ इत्यादौ पुरुषौ इत्यादेः संज्ञा स्यादिति वाच्यम् अर्थवत्वेनैव वारणात्। प्रत्ययार्थो हि विशिष्टे एव अन्वेति न तु उत्तरपदार्थमात्रे येन पुरुषौ इत्यस्य अर्थवत्वं स्यात्। यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न इत्यत्र राजपुरुषौ इति स्वीकरोति। राजपुरुषौ इत्यत्र पुरुषौ इत्यादेः संज्ञा स्यात्। कुतः? यत्र सङ्घात पुरुषौ इति शब्दं स्वीकरोतु। यत्र सङ्घात पुरुष औ इत्यपि एकः सङ्घातः, पुरुष इति एकः, औ इति सङ्घातः। द्वितीयनियमः अत्र न प्रवर्तते। प्रकृतिप्रत्ययभाव अनापन्नं नास्ति, आपन्नमेव अस्ति इति कृत्वा अत्र इदं न स्यात्। इदानीं किं पृच्छति? राजपुरुषौ इत्यादौ पुरुषौ इत्यादेः संज्ञा स्यात्। संज्ञा स्यात् कुतः? यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न तस्य चेत् भवति तर्हि समासस्यैव इत्युक्तम्। पुरुषौ यद्यपि अयं समासो नास्ति, परन्तु राजपुरुषौ इत्यादौ पुरुषौ इत्यादेः प्रातिपदिकसंज्ञा स्यात्। किमर्थं स्यात्? किमर्थं स्यात्? नियमः कः? यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न तस्य चेत् भवति तर्हि समासस्य इत्युक्तम्। पुरुषौ इत्यत्र यत्र सङ्घाते पूर्वभागः पदमस्ति वा?
अस्ति न सः किं चिन्तयति राजपुरुषौ इत्यत्र पुरुषा इति राजन्नस् पुरुषासु इति समासः कृतः अनन्तरं द्विवचनं कृतं मया इदानीम् अन्तर्वर्तिविभक्त्या तत् पदमेव पुरुषा पुरुषा इत्यस्मात् सुविभक्तिः यः उत्पन्नः सः पदमेव तस्मात् सु इत्यस्ति यः औ इति श्रूयते तद् विशिष्टात् उत्पन्नः अतः यत्र संघाते पूर्वभागः पदम् यद्यपि उत्तरः यः उत्तरः प्रत्ययो न इति तद् कौमुद्यां नोक्तं खलु तदुच्यते पुरुषौ इत्यादेः पुरुषौ इत्यादौ यत्र संघाते पूर्वभागः पदमस्ति उत्तरस्तु प्रत्ययो न तस्य चेत् भवति तर्हि समासस्यैव इत्युक्तम् तथा अस्यापि प्रातिपदिकसंज्ञा स्यात् इदानीं केवलं भवता नियमेन व्यावृत्तिः कदा कर्तुं शक्यते इदम् एतादृश समुदायः समासे वाक्ये एव प्रसिद्ध्यति इति स्वीकृत्य वाक्यस्य व्यावृत्तिः कृता मया किं चिन्त्यते मया किम् उच्यते पुरुषौ इत्यत्रापि एतादृश संघातः प्रसिद्ध्यति नाम राजपुरुषौ इत्यत्र पुरुषौ इत्यत्रापि अयं संघातः प्रसिद्ध्यति चेत् अस्य किमर्थं वारणं क्रियते इति पृष्टम् अयं बल्बजः प्रश्नः इति समाधानं कृत्वा प्रत्यय अर्थवत्वेनैव वारणात् तत्र तदर्थं प्रयासः न कर्तव्यः प्रत्ययार्थो हि विशिष्टे एव अन्वेति न तु उत्तरपदार्थमात्रे येन पुरुषौ इत्यस्य अर्थवत्वं स्यात् न सिद्ध्यति आपत्तिमात्रं करोति यत्र संघाते पुरुषौ इति तु भवन्तः किं चिन्तयन्ति राजपुरुषौ इति समासः पुरुषौ इति समासो नास्ति इति समास एकदेशे एव खलु प्रश्नः सम्यक् अवगन्तव्यः राजपुरुषौ सः किं चिन्तयति पुरुषौ इत्यस्ति अयं समासो नास्ति इति वक्तुं प्रभवसि वा नास्ति समासान्तर्गत एव खलु समासान्तर्गतस्य समासत्वं नास्ति इति वक्तुं न शक्यते अयं समास एव एवं वक्तुं समासो नास्ति वा सर्वं मास्तु राजपुरुषौ इत्यत्र पुरुषौ इति समासान्तर्भूतं वा न वा समासान्तर्भूतस्य समासत्वम् अस्ति वा न वा तावत् पर्याप्तं प्रष्टुः अभिप्रायः सः एव तावत् समासान्तत्वं स्वीक्रियते चेत् तथापि तत्र पूर्वपदत्वं समासान्तत्वं न समासत्वं तत्र स्वीक्रियते पूर्वपदत्वम् अस्ति अन्तर्वर्तिविभक्त्या पदत्वम् अस्ति अन्तर्वर्तिविभक्ति राजन्यस् पुरुषासु इत्यस्मात् खलु सुप्रत्ययः औ प्रत्ययः जातः अन्तर्वर्तिविभक्त्या पदत्वम् अस्ति यत्र संघाते पूर्वभागः पदम् उत्तरस्तु केवलप्रत्ययो नास्ति इति सः किं चिन्त्यते तस्मात् विहितः प्रत्ययो नास्ति इति चिन्तयति उत्तरस्तु प्रत्ययो न तादृशसमुदायस्य चेत् भवति तर्हि समासस्य यथा राजपुरुषः इति समुदायः जातः पुरुषौ राजपुरुषौ इति समुदायादपि पुरुषौ राजपुरुषः इत्यस्यापि प्रातिपदिकसंज्ञा विभक्त्युत्तरन्तरं पुरुषौ इत्यस्यापि प्रातिपदिकसंज्ञा स्यात् इति चिन्तयति परन्तु अयं प्रश्नः न समीचीनः किं समाधानं वदति विशिष्टाद्यः प्रत्ययः उत्पन्नः प्रत्ययः प्रकृत्यर्थगतविशेषं ब्रूयात् प्रकृत्यर्थेन खलु तस्य अन्वयः उत्पन्नानां प्रत्ययानां प्रकृत्यर्थाभिधायकत्वं वक्तव्यं परन्तु उत्पन्नः प्रत्ययः विशिष्टादुत्पन्नः प्रत्ययः विशिष्टगतां संख्याधिकमेव वक्तुं प्रभवति न तु केवलपुरुषगतसंख्यां वक्तुं न प्रभवति इति कृत्वा येन तस्य अर्थवच्छब्दस्वरूपस्य खलु प्रातिपदिकसंज्ञा वक्तव्या अयम् इदम् अर्थवच्छब्दस्वरूपमेव नास्ति इति समाधानम् अनेन किम् उक्तं भवति अयं प्रश्नः केवलं सम्भवदुक्तिकतया उक्तं किं समासे अस्ति इति कृत्वा समासावयवत्वं वारयितुं न शक्यते इत्यपि प्रष्टुस्तु बलमस्ति यथा प्रष्टुः बलमस्ति तथा समाधानस्यापि कदाचित् किं भवति प्रश्नः महान् भवति समाधानं तु इतोपि सम्यक् वक्तव्यं भवति इति अनेन केचन प्रश्नाः एवं भवन्ति प्रश्ने तस्य तात्पर्यं नास्ति सिद्धान्ते इतोपि स्वारस्यं वक्तव्यम् इत्यभिप्रायेणैव सिद्धान्ते एकार्थी भावः खलु केचन प्रश्नाः प्रश्ने तात्पर्यं न सन् तेषां प्रश्नीकरणे तात्पर्यं न सिद्धान्तिनः अभिप्रायः इतोपि स्पष्टं वक्तव्यः इत्यभिप्रायेणैव केचन प्रश्नाः भवन्ति तादृशेषु अयमेकः अत्र प्रश्ने महान् विचारः न कर्तव्यः भो एतादृशपुरुषौ इत्यत्र अर्थवत्वमेव नास्ति नाम
ग्रन्थकारः तम् अंशं शिक्षयितुमिच्छति। विशिष्टादुत्पन्नः प्रत्ययः विशिष्टादिगतसंख्यामेव बोधयितुं समर्थः। विशिष्टे विशिष्टार्थः यः तत्रैव अन्वेतुं प्रभवति, न तु एकदेशेन इति व्युत्पादयितुम् इच्छति। आचार्य समाधानम् अवगतं, तथापि तत्र पुरुष इत्यत्र नाम कुतः पदत्वं नाम पुरुष औ पुरुषानौ पुरुषासु औ खलु राजन्यस् पुरुषस्सु अनन्तरम् परन्तु सुब्लुप्त कृतमेव पूर्वं भवति चेदपि प्रत्ययलक्षणमस्ति खलु। अन्तर्वर्तिविभक्त्या पदत्वं कुत्र गतं? नलमदाङ्ग पदसंज्ञा तु नलमदाङ्गस्य इति न प्रवर्तते, अवश्यं पदत्वम् आयाति। कः उत्तरभागः? कः उत्तरभागः? तदपि औ औ इति उत्तरभागः किमर्थं स्वीक्रियते? स एव खलु उत्तरभागः समासस्य। यः पुरुषौ इति स्वीक्रियते सः समासस्य पूर्वभागोऽपि जातः। समासे स एव पुरुष इत्येव शब्दं स्वीकरोतु, सः प्रत्ययोऽपि नास्ति। भवता पुरुषादौ इति स्वीक्रियते, अत एव मया उक्तम् अत्र प्रष्टुः आशयः अन्वयो नास्ति इति कथने, अत एव अर्थवत्वेनैव वारणं कृतम्। अस्य योजनापि तथैव कृता। पश्यतु, प्रकृतिप्रत्ययसमुदायस्य तु न व्यावृत्तिः प्रत्ययस्य स्वातन्त्र्येण प्रयोगार्थवत्वाभावात्। तत्र यद्यपि शब्दरत्नकारः नियमद्वयं वारयति, पूर्वोक्त यत्र संघाते पूर्वभागः पदमित्यपि नियमो मास्तु, प्रकृतिप्रत्ययभाव अनापन्नसंघातस्य इत्यपि मास्तु। कुतः? अर्थवत् समुदायानां समासग्रहण नियमार्थम् इति भाष्यकारेण उक्तम्। स्वातन्त्र्येण प्रयोगार्हः अर्थवान् नाम स्वातन्त्र्येण प्रयोगार्हार्थवत् समुदायः इत्यर्थः। स्वातन्त्र्य यस्य पदस्य स्वतन्त्रेण प्रयोगार्हता भवति तद् पदमिति व्यवह्रियते, तादृशं तु पुरुषौ इत्यस्य नास्ति इति तमंशम् अत्र अयम् अंशः योजनीयः। तत्तु अस्ति कथम् अयं पूर्वभागः कथं पदं भवति। नियमे प्रवृत्ते खलु एव ग्रन्थः कथं वर्तते। आद्यपक्षे न च आद्यपक्षे राजपुरुषौ इत्यादौ पुरुषौ इत्यादेः संज्ञा स्यात् इत्युक्तम्। आद्यपक्षे नाम यत्र संघाते पूर्वभागः पदं, तर्हि ग्रन्थकारः किं चिन्तयति? पुरुष इत्यस्य अन्तर्वर्तिविभक्त्या पदत्वं वर्तते, उत्तरपदत्वं च नास्ति इति वक्तव्यम्। इदानीं भवता पृष्टं तस्य सु इति उत्तरपदमेव, प्रत्ययस्तु प्रत्ययो न इति। उत्तरस्तु उत्तरः इत्यनेन किं स्वीकर्तव्यं? भवता स्वीक्रियते पुरुष औ इत्यत्र औ इति एकः, तथा किं सः अस्य उत्तरो नास्ति इति तदा वदति। विचित्रं किं, राजपुरुषौ इत्यत्र विशिष्टात् प्रत्ययः उत्पन्नः, उत्तरत्वं परत्वमात्रं वा विहितत्वं वा? मया इतः अर्थं स्वीक्रियते, ततः नियमभञ्जनार्थं पूर्ववर्तिनियमभञ्जनार्थं येन केनापि प्रकारेण नियमभङ्गः कर्तुं शक्यते इत्यभिप्रायेण अयं वादे नियमः। इदानीम् अग्रे नियमं यः वदति, उक्ते नियमे भङ्गः कर्तव्यः। नियमे भङ्गं कथं स्वीकरोति? अन्तर्वर्तिविभक्त्या पदत्वं स्वीकरोति, उत्तरपदत्वं तु स्वकीयमेव, स्वयम् उत्तरपदं खलु, स्वयम् उत्तरपदं पर्याप्तं, नियमस्तु आगतः इत्यभिप्रायेण पृच्छति। इदं कर्तुं शक्यते। वादे अयं तस्य बुद्धेः परीक्षणमेव खलु। वादे वक्तुः बुद्धेः परीक्षणं, तदा समाधानम् उक्तवान् अर्थवत्वमेव नास्ति इति समाधानं। तादृशं पदत्वं स्वीकृत्य प्रयोगः अपि भवेत् वा? नापेक्षते, प्रयोगो नापेक्षते। भो लक्षणसमन्वयः अस्ति चेत् पर्याप्तम्। राजन्यस्य पुरुषसु इत्यत्र प्रयोगार्थं कुत्र उक्तम्? अनेन यत्र संघाते पूर्वभागः पदमित्युक्तम्, अस्य पदस्य प्रयोगार्हता इति कुत्र उक्तं? तदर्थमेव अग्रे शेखरग्रन्थः शब्दरत्नग्रन्थः प्रवर्तते। इदम् उभयं मास्तु। प्रयोगार्हतां स्वीकृत्य स्वातन्त्र्येण प्रयोगार्हार्थवत् पदत्वमेव यदि अभिमतं, तर्हि इदमुभयं त्यज्यताम्। इदमुभयं त्यज्यताम्। यथा अत्र इदम् अवश्यं ध्येयं। किम् अत्र मया उक्तं खलु, अत्र प्रश्ने ग्रन्थकर्तुः तात्पर्यं नास्ति, अत्र विशेषं वक्तुं। वादग्रन्थे एवमेव केचन मया उक्तं, प्रातरपि उक्तं, यदा पठ्यन्ते वादनियमाः अपि ज्ञातव्याः। तन्नियमानुसारेण पङ्क्तिः केन अभिप्रायेण भाषते इति तस्य अभिप्रायः ज्ञातश्चेत् इदानीं द्वयोः
द्वयोः चर्चा इयं। तत् वादो नाम वादो नाम भवद्भिः प्रातः प्रभृति इदं चिन्तितं वा? वादो नाम तत्त्वबुभुत्सुः कथावादः। द्वौ तत्त्वबुभुत्सु तत्त्वबुभुत्सोः कथावादः। अत्र किं तत्त्वम् इति द्वौ जिज्ञासां कुरुतः तयोः यः परस्परं सल्लापो भवति सः वादः इत्युच्यते। कलहः न वादः। अत्र तादृशः वादः अभिमतः। तत्त्वबुभुत्सोः कथावादः। नियमस्य फलमाह नन्वेवमपि मूलकेनोपदंशम् इत्यादौ वाक्यस्य संज्ञा दुर्वारा कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणादिति चैन्मैवं समासग्रहणकृतनियमेन परत्वात् बाधनात् एवञ्च कृत्तधितसूत्रे कृद्ग्रहणपरिभाषा नोपतिष्ठते एव इति निष्फलत्वादिति तत्त्वम्। इदमपि मूल एतावतापि पुनः नियमस्य मूलकेनोपदंशम् उपदंशस्तृतीयायां खलु उपदंशस्तृतीयायाम् इति सूत्रेण तत्र करणवाचके उपदंशे परे कश्चन प्रत्ययविषयः नमुल् प्रत्ययो विधीयते। नमुल् प्रत्ययः विधीयते उपदंशम् इति भवति। मूलकेन उपदंशम् दंशधातोः नमुल् प्रत्यये सति दंशम् इति जातम्। मूलकेन उपदंशं तत्र उपदंशस्तृतीयायाम् इति तृतीया प्रभृतिन्यन्यतरस्याम् इति सूत्रेण मूलकोपदंशं मूलकेनोपदंशम् इति रूपद्वयं भवति। मूलकोपदंशम् इत्यत्र अस्माकं विवादो नास्ति। तत्र तृतीया प्रभृतिन्यन्यतरस्याम् इति सूत्रेण विकल्पेन यदा रूपद्वयं मूलकेन उपदंशम् इति रूपं भवति इदानीं मूलकेन उपदंशम् इत्यस्य प्रातिपदिकसंज्ञा स्यात्। प्रातिपदिकसंज्ञा स्यात् सत्यां प्रातिपदिकसंज्ञायां सुबोधातुप्रातिपदिकयोः इत्यनेन लुक् स्यात्। तर्हि मूलकोपदंशम् इत्यस्य विकल्पविधानं व्यर्थं स्यात्। मूलकोपदंशम् इत्यत्र तु समाससंज्ञायां सत्यामपि क्लेशो नास्ति, तृतीया तु लुप्ता इव। इदानीं मूलकेन उपदंशम् इत्यपि प्रयोगः इष्यते। उपपदे तृतीया श्रवणम् इष्यते। कुम्भेनकारः इति न भवति खलु। कुम्भस्य कारः कुम्भकारः इति विभक्तिः श्रूयते वा? कुम्भकारः खलु। अत्र तु विभक्तेः श्रवणम् इष्टं। मूलकेनोपदंशम् इति वृत्तिः। वृत्तिमध्ये इदं वाक्यं न मूलकेनोपदंशम् इति कृदन्तं। तत्र प्रश्नः कः इत्युक्तौ भवद्भिः मूलकेनोपदंशम् इत्यस्य वाक्यस्य संज्ञा दुर्वारा। यत्र सङ्घाते पूर्वभागः पदम् अस्ति मूलकेन इति पदम्, यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न तर्हि तस्य समासस्यैव मूलकेनोपदंशम् इति समासः एव। यद्यपि वाक्यं परन्तु उक्तं खलु वृत्तिः अत्र अत्र प्रातिपदिकसंज्ञा प्राप्नोति। सत्यां प्रातिपदिकसंज्ञायां पुनः तृतीयायाः लुक् स्यात् इति पृष्टे कुतः तत्रापि यत्र मूलकेनोपदंशं तत्रैव प्रश्नं पृच्छति। तत्र किमर्थं नास्ति मूलकोनोपदंशम् इत्यत्र क्लेशः एव नास्ति। यत्र मूलकेन समासग्रहणकृतनियमेन यत्र मूलकेन इति तृतीया श्रवणमिष्यते तत्र तत्रापि अवश्यं मूलकेन इत्यस्य उपदंशमित्यनेन कश्चन उपपदसमासः कर्तव्यः, अवश्यं कर्तव्यः, सन्देहः एव नास्ति चेत् तत्र अवश्यं समासग्रहणकृतनियमेन तत्र व्यावृत्ते तत्र प्रातिपदिकसंज्ञा स्यात् खलु। वाक्यं न प्रश्नं पृच्छतु, प्रश्नं पठतु। नन्वेवमपि मूलकेनोपदंशम् इत्यादौ वाक्यस्य संज्ञा दुर्वारा। अभिप्रायम् इदानीम् इतोपि अभिप्रायः वक्तव्यः। किमर्थम् मूलकेनोपदंशम् इत्यत्र अत्र कृदन्तं किम्? कृदन्तं किम्? नमुल् प्रत्ययः कृत् प्रत्ययः। इदानीं कृत् प्रत्ययः यस्मात् विहित कथं कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणमिति यद्यपि परिभाषायाम् अपिशब्दो वर्तते, अपिशब्दः एवार्थकः। नखविदलनम् इति अस्ति, नखनिर्भिन्नः इति।
निर्भिन्नः इत्यत्र भिन्नः इति कृदन्तं निर्भिन्नः इति कृदन्तं वा तर्हि निर्भिन्नः इत्यत्र भिन्नः कृदन्तं वा नास्ति नियमः कः अनया परिभाषया किं क्रियते यदा गतिर्वा कारकं वा पूर्वपदं भवति चेत् तद्विशिष्टस्यैव कृदन्तता इति व्यवस्थाप्यते किं क्रियते गतिः वा कारकं वा यत्र पूर्वपदं भवति निर्भिन्नम् इत्यत्र भिन्न केवलं भिन्नः इति शब्दः कृदन्तो भवति निः इति उपसर्गः योज्यते चेत् तत्र भिन्नः इति न कृदन्तं निर्भिन्नशब्द एव कृदन्तं भवति इदानीं मूलकेनोपदंशम् इति उपदंशस्तृतीयायाम् इति इदानीं मूलकेन इति कारकं गतिकारकोपदानां कृद्भिः सह समासवचनम् अतः अत्र कारकं पूर्वपदं भवति इति कृत्वा कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणं कारकविशिष्टस्यैव कृदन्तता इदानीं कृदन्तं किं मूलकेनोपदंशमित्येव कृदन्तं मूलकेनोपदन्तं तस्य कृदन्तत्वप्रयुक्तप्रातिपदिकसंज्ञा प्राप्ता पूर्वं तद्धितग्रहणवदेव परन्तु मूलके इदानीं मम कः आशयः मूलकेनोपदंशम् इत्यत्र मया सामान्यतः कृदन्तप्रयुक्तप्रातिपदिकसंज्ञा क्रियते पूर्वं मया जन्मवान् इत्यादौ आशंका कृता कथं तत्र तद्धितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञा प्राप्नोति तद्धितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञायां प्राप्तायामपि नियमेन व्यावृत्तिर्भवति इत्युक्तं खलु तद्वदत्रापि मूलकेनोपदंशम् इत्यस्मिन् लक्ष्ये कृदन्तत्वप्रयुक्तप्रातिपदिकसंज्ञा कर्तव्या यदि तद्धितान्तात् नियमः परश्चेत् किं कृदन्तात् नियमः परो नास्ति वा अवश्यं परः भवति तद्धितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञां नियमः बाधते चेत् कृदन्तत्वप्रयुक्तप्रातिपदिकसंज्ञां नियमः न बाधते वा अवश्यं बाधते इति वक्तव्यं मूलकेनोपदंशम् इत्यस्य प्रातिपदिकसंज्ञा न स्यात् खलु तत्र नियम समासग्रहणकृतनियम यत्र सङ्घाते पूर्वभागः पदं यत्र उत्तरस्तु प्रत्ययो न इत्युक्तौ यत्र सङ्घाते पूर्वभागः पदं मूलकेन इति उत्तरस्तु प्रत्ययो न तर्हि चेत् भवति तर्हि समासस्यैव नायं समासः इति कृत्वा मूलकेनोपदंशम् इत्यस्य प्रातिपदिकत्वं न स्यात् इति नन्वेवमपि मूलकेनोपदंशम् इत्यादौ वाक्यस्य संज्ञा दुर्वारा कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणादित्येन समासग्रहणकृतनियमेन परत्वात् बाधात् न प्राप्ता ओ मया प्राप्नोति इत्युक्तं वा अथवा न मया किञ्चित् मया पूर्वं सिद्धान्ते एव उक्तः आपत्तिः कथं वक्तव्या इदानीं समासग्रहणकृतनियमेन भवता किं कृतं मूलकेनोपदंशम् इत्यादौ वाक्यस्य संज्ञा दुर्वारा समीचीनं सः पूर्वपक्षी किं चिन्तयति मूलकेनोपदंशम् इत्यत्र इदं वाक्यं सामान्यतः इदं वाक्यम् इति खलु अस्माभिः चिन्त्यते मूलकेन उपदंशम् इति वाक्यम् इति चिन्तयित्वा वाक्यस्य व्यावृत्तिः क्रियते पूर्वपक्षी किं चिन्तयति इदं वाक्यं नास्ति कुतः तृतीया प्रभृतिन्यन्यत्र स्याम् इति अनुशासनेन तृतीयायाः विकल्पेन लोपविधानात् इदं प्रातिपदिकमेव भवति वाक्यभिन्नमेव भवति वाक्यभिन्नं भवति इति कृत्वा यदा भवता नियमः कः कृतः तदा मया पूर्वं तदेव अर्धं झटिति सिद्धान्ते कृतम् अयम् अत्र समासोऽपि कर्तव्यः उपपदसमासोऽपि अस्ति खलु मूलकेन इत्यस्य उपदंशशब्देन च समासः कृतः यदा समासः कृतः यद्यपि तृतीया श्रूयते इति मात्रेण वाक्यत्वं मूलकेनोपदंशं मूलकेनोपदंशम् इत्यत्र तृतीया श्रवणमात्रेण अस्य वाक्यत्वमेव नास्ति समासत्वमपि अस्ति समासस्तु उपपदसमासस्तु कृतः खलु उपदंशस्तृति मूलकेनोपदंशं वा इत्युच्यतां मूलकोपदंशं वा उच्यताम् उभयत्रापि समासस्तु अस्ति एव तृतीया प्रभृतिन्यन्यत्र स्याम् इत्यनेन तृतीयायाः लोपः वार्यते अवगतं वा समासस्तु उभयत्र समानः परन्तु तृतीया श्रूयते इति कृत्वा वाक्यं समासश्च कृतः इति समासः इदानीं वद समासेन व्यावृत्तिः कर्तव्या समासग्रहणकृतनियमेन वाक्यस्य व्यावृत्तिः कर्तव्या इदानीं वाक्यमिति स्वीकर्तव्यं वा समासः इति स्वीकर्तव्यं वा उभयमस्ति खलु तृतीय वाक्यं नाम किं समासात् विलक्षणं वा
तदेव वदति अत्र अवगतं वा अत्र समासत्वम् अस्ति न तु वाक्यम् उभयमस्ति तृतीया श्रूयते खलु भवतां सौकर्यार्थम् इतोपि एकं वक्ष्यामि अत्र चित्रप्रभायाम् अहम् इदं व्याख्यानम् अधिकं पश्यामि कुत्र स्मः प्रकृतिसूत्रेऽर्थसमुदायानां पश्यन्तु चित्रप्रभायां लिखन्ति अत्र इदं मया उक्तम् उभयसाधारणं तत् मूलकेनोपदंशम् इत्यत्र उपदंशम् इति उपदं सामान्यतः मूलकेन इति पृथक् उपदंशम् इति केवलं कृत्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणमिति परिभाषा इदानीं मास्तु तदभावे सामान्यतः कृदन्तं किं निर्भिन्नम् इत्यत्र भिन्नम् इत्येव कृदन्तमिति मतिर्भवति वस्तुतः नास्ति उपदंशम् इति कृदन्तं खलु नमल् प्रत्ययः तत् कृदन्तमस्ति कृदन्तत्वात् तस्य प्रातिपदिकसंज्ञा इष्यते तदेव वदन्ति उपपूर्वात् अतः पूर्ववाक्ये कृदन्तमिति स्वीकृत्य कृत्तधितसमासाश्च इति सूत्रेण तस्य प्रातिपदिकसंज्ञा प्राप्ता इदं तु स्पष्टं केवलं मूलकेन इति त्यज केवलम् उपदंशम् इति पदम् एकं स्वीकुर्मः तस्य कृदन्तत्वबुद्धिरस्ति यदावत्पर्यन्तम् अस्माकं कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणमिति परिभाषा संस्कारो नास्ति तदा उपदंशमित्येव कृदन्तं स्वीकुर्मः तन्मात्रस्य प्रातिपदिकसंज्ञा भवतु को दोषः उपदंशम् इत्यत्र तत्र विशिष्टाविभक्तिः श्रोतव्या तन्मात्रस्य प्रातिपदिकसंज्ञायां को दोषः इत्युक्तौ तदा इदानीं ग्रन्थकारेण उक्तं तथा वक्तुं न शक्यते नन्वेमपि मूलकेनोपदंशम् इत्यादौ वाक्यस्य कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषा सहकारेण इतोपि स्पष्टं वक्तव्यं चेत् मम मूलकेनोपदंशम् इत्यत्र उपदंशम् इत्यस्यैव प्रातिपदिकसंज्ञा इष्यते इति चिन्त्यताम् मूलकेनोपदंशम् इत्यस्य प्रातिपदिकसंज्ञा उपदंशम् इति मम कुत्र प्रातिपदिकसंज्ञा इष्यते उपदंशम् इति वस्तुतः अयं सिद्धान्तो नास्ति भवतां सौकर्यार्थम् उच्यते चित्रप्रभायां किञ्चित् उपदंशम् इत्यस्य प्रातिपदिकसंज्ञा इष्यते परन्तु उपदंशम् इत्यस्यापि प्रातिपदिकसंज्ञा कर्तुं मया न शक्यते कुतः नियमः कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणं यद्यपि मया समासग्रहणकृतनियमेन अत्र प्रातिपदिकसंज्ञा न क्रियते मूलकेनोपदंशम् इति यद्यपि इदं समस्तं परन्तु यतः श्रुतिया तृतीया श्रूयते तद् वाक्यमपि इति कृत्वा यदि अस्य समाससंज्ञा जाता विशिष्टसंज्ञा तर्हि अस्मिन् शब्दसमूहे वाक्यं तृतीय वाक्यत्वं नाम किं विभक्तिश्रवणमात्रेण तस्य वाक्यत्वं मन्यते किञ्चित् शृणोतु मया तदेव उपादयन् अस्मि
भवता किं वक्तव्यं तदेव भवतां सामान्यशब्दैः अत्र विद्यमानैः शब्द अवच्छेदकादिघटपठितैः उक्तं तत् त्यक्त्वा वक्तुम् अहं प्रयासं करोमि। उपदंशम् इत्यस्य प्रातिपसंज्ञा इष्यते इति चिन्त्यताम्। यदि मूलकेन कुतः उपदंशम् उपदंशेन उपदंशाय इति तत्रैव कार्यं दृश्यते। कुतः सर्वत्र उपमूलकेन मूलकेन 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 इत्यत्र विभक्तिविपरिणामो न भवति। अवगतं वा? विभक्तिविपरिणामः कुत्र भवति? मूलकेनोपदंशं मूलकेनोपदंशेन मूलकेनोपदंशाय मूलकेनोपदंशात् इत्येव प्रयोगाः भवन्ति। तर्हि प्रातिपसंज्ञायाः प्रयोजनं कुत्र दृश्यते? उपदंशशब्दे एव दृश्यते। उपदंशशब्दे एव दृश्यते। परन्तु केवले उपदंशे प्रातिपसंज्ञा कर्तुं न शक्यते। कुतः? किं तत्? गतिकारकोपदानां कृद्भिः सह समासवचनं प्राक्सुबुत्पत्तेः विशिष्टस्यैव प्रातिपसंज्ञा कर्तव्या। विशिष्टस्य प्रातिपसंज्ञा क्रियते चेत् पुनः तदवस्था एव विशिष्टस्य प्रातिपसंज्ञायां कृतायां मूलकेनोपदंशं मूलकोपदंशम् इत्यस्य को भेदः? इदानीं प्रातिपसंज्ञा वर्तते। प्रातिपसंज्ञायाः विधानात् सुप्लुप्तिः स्यात्। भवता एवं प्रष्टव्यं। तृतीया प्रभृतिन्यन्यतरस्यामिति सूत्रं वर्तते। तत्सूत्रसामर्थ्यात् तत्र सत्यां प्रातिपसंज्ञायामपि लोपो न भवति इत्युच्येत। तर्हि तत् प्रयोजनं नास्ति। तत्र स्वरसिद्ध्यैव तत् प्रयोजनं सिद्ध्यति। मूलकेन तृतीयान्तस्वरः इष्यते चेदपि तत्फलं सिद्ध्यति इति कृत्वा तादृशसामर्थ्यं कल्पयितुं न शक्यते। इदानीं मया पूर्वोक्तम् एकम् अत्र योजनीयं। किं तत्? अस्य वाक्यत्वं स्वीकरोतु, पदत्वम्, अस्य प्रत्यान्तत्वम् अस्ति इत्यत्र विवादो नास्ति, समासत्वं नास्ति इत्यत्रापि विवादो नास्ति। भवतां कुत्र विवादः? वाक्यत्वमस्ति इति। वाक्यत्वं नाम समासापेक्षया वाक्यं नाम किं? यत्र विभक्ति श्रूयते तत्रैव खलु। यत्र संघाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न इत्येव खलु समासस्य वाक्यस्य च लक्षणम् उक्तं। तर्हि समासः इदं द्वयमुभय यत्र विभक्तिरपि श्रूयते समासोऽपि श्रूयते, इदं किमर्थं वाक्यं न भवति? तादृशं विचित्रं स्थलमागतम् इदानीम्। अवगतं वा? तदानीं पृष्टम् एकं कार्यं करोतु। अत्र क्लेशः नास्ति। उपदंशशब्दस्यैव समासं प्रातिपसंज्ञां करोतु। विशिष्टस्य क्रियते चेदेव खलु मूलकेन इत्यस्य भवता विभक्तिलोपः। विशिष्टस्य मा करोतु। उपदंशशब्दस्यैव विभक्तिं प्रातिपसंज्ञां करोतु इत्युक्तौ तत् कर्तुं मम अधिकारो नास्ति। कुतः? कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति वर्तते। अवश्यं विशिष्टस्यैव आयाति। विशिष्टस्य आयाति चेत् पुनः मूलकोपदंशम् इत्यत्र विशिष्टस्य प्रातिपसंज्ञा स्यात्। इदानीं वाक्ये तत् पङ्क्तिः तथैव चितामि। इदानीं द्वयमपि मूलकेनोपदंशम् इत्यस्य वाक्यस्य संज्ञादुर्वारात् मया नोक्तं। मूलकेनोपदंशम् इत्यादौ वाक्यस्य संज्ञा। तस्य वाक्यत्वं कथं? विभक्तिश्रवणमात्रेण योजनीयं। भवता तु पूर्वं किं कृतं? समासग्रहणकृतनियमेन वाक्यस्य वारणं जातम्। यदि अत्र समासप्रयुक्तप्राप्तिर्न भवता तु वाक्यत्वात् व्यावृत्तिः नोच्यते, अपि तु अत्र समास प्रातिपसंज्ञा दुर्वारा इत्युच्यते, आपत्तिरुच्यते। इदं कथं सङ्गच्छताम् इत्युक्तौ तस्य वाक्यत्वमपि अस्ति समासत्वमपि अस्ति इति स्वीकर्तव्यं। तदेव पङ्क्त्यर्थः खलु योजनीयः। तैः तत्र एवमेव योजितम्। इदं एतादृशासु पङ्क्तिषु अस्माभिः जागरूकतया व्याख्येयमस्ति। अतः स्वकीय अर्थः न प्रतिपादनीयः। तेन वाक्यपदघटितवाक्यं प्रयुक्तं खलु। किं वदति? मूलकेनोपदंशमित्यादौ वाक्यस्य संज्ञादुर्वारा। अतः वाक्यत्वम् उपपादनीयं। यत्र सङ्घाते तर्हि मास्तु इति वक्तुं न शक्यते। उपदंशमित्यस्यैव प्रातिपसंज्ञां करोमि इति वक्तुं न शक्यते। किं स्यात्? गतिकारकपुरस्यापि ग्रहणात् इति चेन्न समासग्रहणकृतनियमेन परत्वात् बाधनात्। पूर्वोक्तं समाधानम् अत्र सन्धे। तद्धितान्तत्वप्रयुक्तप्रातिपसंज्ञां परत्वाद् नियमः व्यावर्तयितुं प्रभवति चेत् मूलके विशिष्टस्य प्रातिपसंज्ञामपि नियमः व्यावर्तयति। यत्र संघाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न तस्य चेत् भवति तर्हि समासस्यैव इत्युक्तम्। इदानीमपि समासत्वमस्ति एव खलु। इदानीमपि मया उभयमपि अस्ति इत्युक्तम्। उभयमस्ति चेदपि क्लेशो नास्ति। कुत्र? तत्र वाक्यत्वं समासत्वं यदस्ति तद् वाक्यापेक्षया प्रबलम्।
यतः तृतीया प्रभृतिन्यन्यतरस्याम् उपदंशस्तृतीयायां तृतीया प्रभृतिन्यन्यतरस्याम् इति शास्त्रैः समासं विदधाति वाक्यं न विधेयं समासस्तु विधेयः खलु वाक्यं तु स्वभावतः अस्ति इदं वाक्यं भवति इति शास्त्रं वदति वा परन्तु समासो भवति इति वदति उपदंशस्तृतीयायाम् इति उपपद समासं विदधाति इति कृत्वा नमुल् प्रत्ययं विदधाति नमुल् प्रत्ययः तृतीया प्रभृतिन्यन्यतरस्याम् इति तु विशेषं विदधाति इति कृत्वा समासविधानेन तत्र वाक्यत्वापेक्षया समासत्वं प्रबलं जातम् इति कृत्वा समासप्रयुक्त एव नियमः तत्र अधिकं प्रवर्तते इति योजयित्वा अयं ग्रन्थः योजनीयः इति इदं सावधानतया योजनीयं समासग्रहणनियमेन परत्वात् बाधनात् एवञ्च कृत्तद्धितसूत्रे कृद्ग्रहणपरिभाषा नोपतिष्ठते इति नोपतिष्ठते निष्फलत्वात् कुतः कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणं तद्विशिष्टस्य खलु अत्र सा परिभाषा नोपतिष्ठते इति जातं कुतः कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणमिति परिभाषा प्रवर्तेत कस्य प्रातिपसंज्ञा स्यात् विशिष्टस्य प्रातिपसंज्ञा स्यात् विशिष्टस्य तु प्रातिपसंज्ञा नेष्यते समासग्रहणेन नियमेन व्यावृत्तिर्जाता तर्हि परिभाषायाः सञ्चारं कृत्वापि किं साधनीयमस्ति परिभाषायाः सञ्चारं कृत्वा किं कर्तव्यम् उपदंशम् इत्यस्य या प्रातिपसंज्ञा प्राप्ता तां वारयित्वा विशिष्टस्य भवति इति परिभाषया साधनीयमस्ति परन्तु मम उपदंशम् इत्यस्यैव इष्यते परिभाषाया तत् कथं साधितं नियमेन व्यावृत्तिः कृता नियमेन व्यावर्तनेन किं क्रियते अत्र परिभाषायाः सञ्चारः निष्फलत्वात् न क्रियते इत्यर्थः यत् वदन्ति समयः अस्ति वा समयः भवतु निमेषद्वयम् इदम् अत्र नैयायिकप्रक्रियावत् पठामः श्वः नूतनः विषयः आगच्छति अयं विषयः समाप्यते यत्र समासग्रहणं न नियमार्थं किन्तु विध्यर्थमेव इतः परं नैयायिकपक्षः अत्रैव समाप्यते इतः परं नैयायिकानां पूर्वपक्षः ते अर्थवत् सूत्रस्य कृत्तधितसमासाश्च इति सूत्रस्य यादृशम् अर्थं वदन्ति तादृशम् अर्थं स्वीकुर्वन्ति तस्य खण्डनं च कुर्वन्ति नैयायिकपक्षस्य नैयायिकानाम् आशयम् उक्त्वा तथा न वक्तव्यम् इति ते समासग्रहणस्य नियमार्थत्वं न मन्यन्ते विध्यर्थत्वमेव मन्यन्ते मास्तु विध्यर्थत्वं ग्रन्थः विरुध्येत खलु अतः नैयायिकानां पक्षमनूद्य तदस्य खण्डनं कृत्वा तथा नैयायिकोक्तरीत्या अत्र व्याख्यानं कर्तुं न शक्यते इति व्यवस्थापयति तेन कृत्तधितसमासाश्च इति सूत्रं समाप्यते श्वः पठामः गृहीतं वा विषयः गृह्यते वा मूलकेनोपदंशम् इति तु श्रद्धया ज्ञातव्यं सः प्रश्नस्तु विलक्षणः प्रश्नस्तु वाक्यपदघटितवाक्यमस्ति तत् श्रद्धया तस्य वाक्यत्वं कथम् इति प्रथमं वदतु परिभाषा नित्या न परिभाषायाः अप्रवृत्तिरुच्यते अनित्या इत्यन्यत् विषयत्वमेव नास्ति इत्युच्यते प्रयोजनं नास्ति इति कृत्वा न